वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्री जगन्नाथो मद्गुरु श्री जगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ओम शांति शांति शांतिः। अस्तु, अयं द्वितीयः पाठः विभक्त्यर्थप्रकरणे। ह्यस्तनपाठस्य विषये किमपि प्रष्टव्यं वा? न महोदय। अस्तु, तर्हि वयम् अग्रे सरामः। अहं स्क्रीन् शेर् करोमि, मम फलकं दर्शयामि। शेर् स्क्रीन्, एण्टैर् स्क्रीन्। अत्र किञ्चित् दृश्यते, अस्य अस्तु, एतत् पर्याप्तम्। दृश्यते वा? दृश्यते महोदय। अस्तु, विभक्त्यर्थप्रकरणम् अत्र द्वितीयः पाठः। तर्हि ह्यः के विषयाः चर्चिताः इति किञ्चित् पुनरावर्तनं भवतु। सुप्रत्ययाः केभ्यः विधीयन्ते? प्रातिपदिकेभ्यः सुप्रत्ययाः विधीयन्ते। तिङ्कृत् प्रत्ययाः केभ्यः विधीयन्ते? धातुभ्यः विधीयन्ते। इदानीं प्रतिप्रत्ययं कश्चन विशिष्टः अर्थः भवति इति अस्माभिः ह्यः ज्ञातम्। तथैव सुप्रत्ययानां कः अर्थः भवति, कस्मिन् अर्थे ते प्रत्ययाः विधीयन्ते इत्यस्य उत्तरम् अस्ति कारकादिषु अर्थेषु। इदानीं कारकादिषु इत्यस्य कः अर्थः, तस्य पदस्य कः अर्थः? कारकम् आदिः येषां सः कारकादिः इत्युक्ते आवलिः वर्तते, काचित् आवलिः वर्तते। आवलिः नाम लिस्ट्। अस्याम् आवल्यां बहूनि पदानि सन्ति। तत्र कारकम् इति प्रथमं पदं। कारकम् आदिः यस्यां सा कारकादिः इति उच्यते। इत्युक्ते कारकम् इति कश्चन प्रधानम् अर्थः, अन्येषु अर्थेषु अपि सुप्रत्ययाः विधीयन्ते इति अस्माभिः अवगन्तव्यम्। अतः तत्र आदिपदस्य प्रयोगः कृतः। अनेन ज्ञायते यत् अस्तु, तर्हि अन्येषु अर्थेषु अपि सुप्रत्ययाः विहिताः भवन्ति। तर्हि कतिविधाः एते सुप्रत्ययाः? सुप्रत्ययाः नाम विभक्तिप्रत्ययाः एव। तदेव अत्र लिखितं, विभक्तिः कतिविधा इति। प्रायः विभक्तिः चतुर्विधा, किन्तु अधुना तावत् वयं विभक्तिः द्विविधा इति अवगच्छामः। तत्र प्रथमं लिखितम् अस्ति कारकविभक्तिः इति, द्वितीयं लिखितम् अस्ति उपपदविभक्तिः इति। उपपदविभक्तिः नाम समीपे विद्यमानं पदम् उपपदम् आश्रित्य विभक्तिः विधीयते। कारकविभक्तिः नाम कारकम् आश्रित्य विभक्तिः विहिता भवति। पुनः प्रश्नः, कारकं नाम किम् इति? कारकं च क्रियान्वयी इति उच्यते। यत् पदं क्रियाम् अनुसरति, क्रियाम् अन्वेति, तत् कारकम्। कारकाणि षट् इत्यपि अस्माभिः ह्यः ज्ञातं। कर्ता, कर्म, करणं, सम्प्रदानम्, अपादानम्, अधिकरणम्। ततः अग्रे कस्य कारकस्य का विभक्तिः विधीयते इत्यपि प्रश्नः अस्माभिः अवलोकितः। तदेव अत्र अधः लिखितं। कर्तृकारकम् अधुना तृतीया इत्येव स्वीकुर्मः। अस्मिन् पाठे प्रथमा इत्यस्यापि उल्लेखः भवति। कर्मकारकं द्वितीया, करणकारकं तृतीया, सम्प्रदानकारकं चतुर्थी, अपादानकारकं पञ्चमी, अधिकरणकारकं सप्तमी। सन्देशः प्राप्तः वा? तर्हि षष्ठी विभक्तेः किं स्थानम् इति अस्माकं मनसि जिज्ञासा। या विभक्तिः कारकादिषु अर्थेषु न विहिता किन्तु सम्बन्धार्थे विहिता,
सा षष्ठी विभक्ति। संबंधार्थे विहिता षष्ठी विभक्तिः कारक विभक्तिः न भवति। तर्हि अन्यस्मिन् अर्थे विहिता षष्ठी विभक्तिः कारक विभक्तिः भवति वा इति प्रश्नस्य उत्तरम् आम् भवति। कुत्र इत्युक्ते अत्र कोष्टके अस्माभिः एव लिखितं कर्तृकारकम् इत्यस्य कृते षष्ठी कृद्योगे, कर्मकारकम् इत्यस्य कृते षष्ठी कृद्योगे। एतदपि अत्र लिखितं, किन्तु सम्प्रति अस्माकं पाठ्यक्रमे अस्य विषयस्य चर्चा नास्ति इति कृत्वा अहमपि एतं विषयं त्यक्तवान्। अनन्तरं कदाचित् यदा अस्माकम् अवकाशः भवति तदा वयं ज्ञास्यामः। तर्हि कारकार्थाः नाम विभक्त्यर्थाः एव। कारकस्य यः अर्थः भवति सः एव अर्थः विभक्तेः अपि भवति। एतावत् पर्यन्तं ह्यः अस्माभिः विचाराः चर्चिताः। कानिचन सूत्राणि अपि दृष्टानि। तेषु सूत्रेषु अनभिहिते इति एकं प्रथमं सूत्रम् अस्माभिः अवलोकितम्। एतत् अधिकारसूत्रम् अस्ति। ततः परमेव इत्युक्ते 232 इत्येव कर्मणि द्वितीया इति अपरं सूत्रम् अस्ति। अत्र अनुवृत्तौ अनभिहिते इति पदमपि स्वीकर्तव्यं। तर्हि वृत्तिसहितम् अनभिहिते कर्मणि द्वितीया इति सूत्रं, सम्पूर्णं सूत्रम्। अधिकारसहितम् अनुवृत्तिसहितम् अनभिहिते कर्मणि द्वितीया। अस्य कः अर्थः? अनुक्ते कर्मणि, अत्र सतिसप्तमी प्रयोगः। यदि कर्मविषये किमपि न उक्तम् अनुक्ते कर्मणि, तदा कर्मपदात् द्वितीया विभक्तिः विधीयते। तस्य उदाहरणं हरिं भजति इति। इदानीं संक्षेपः इति अहम् एकं कोष्टकं रचितवान्। एतत्तु ह्यः एव दृष्टम् अस्माभिः। अस्तु, अनभिहिते यदि कर्मविषये किमपि न उक्तं चेत् कर्मपदं द्वितीया विभक्तिं स्वीकरोति, कर्तृपदं प्रथमा विभक्तिं स्वीकरोति। अभिहितं चेत् इत्युक्ते कर्मपदस्य विषये क्रियापदं वदति चेत् तर्हि तद् अभिहितम् इति उच्यते। तस्मिन् प्रसंगे कर्मपदं प्रथमा विभक्तिं स्वीकरोति, कर्तृपदं तृतीया विभक्तिं स्वीकरोति इति अस्माभिः ह्यः अवलोकितम्। अस्मिन् प्रसंगे कर्म इति कर्मकारकम् इत्यस्य कः अर्थः इत्यपि ज्ञातं। कर्तुः ईप्सिततमं कर्म, कर्तुः ईप्सिततमं कर्म। कर्तुः क्रियया आप्तुम्, आप्तुं नाम प्राप्तुं, प्राप्तिः। यत् इष्टतमं भवति तत् कारकं कर्मसंज्ञं भवति। यथा हरिं भजति, अत्र कश्चन कर्ता अस्ति। भजनक्रियाद्वारा सः हरौ प्रसन्नतां प्राप्तुमिच्छति। सा च प्रसन्नता हरौ वर्तते इति कृत्वा अत्र हरिशब्दः द्वितीया विभक्तिं प्राप्नोति कर्मसंज्ञकत्वात्। हरिं भजति इति रूपसिद्धिः। एतद् नूतनम् एकं कोष्टकं मया अद्य अत्र रचितम्। इदानीं सम्यक् दृश्यते इति अहं मन्ये। अहं किं कृतवान् इत्युक्ते आदौ कारकाणि, प्रथमे स्तम्भे कारकाणि लिखितवान्, द्वितीयस्तम्भे तत्तत् कारकसम्बद्धसूत्रं लिखितवान्। एतानि सर्वाणि सूत्राणि अस्माकं ग्रन्थे एव सन्ति। अत्र ग्रन्थे तु आवलिरूपेण लिखितमस्ति, न तु कोष्टकरूपेण। अत्र तु अहं कोष्टकरूपेण लिखितवान्। तृतीयः स्तम्भः अस्ति विभक्तिः इति। तत्तत् कारकं प्रति का विभक्तिः इति अत्र निर्दिष्टा। केन सूत्रेण सा विभक्तिः विधीयते इत्यत्र प्रमाणं निरूपयितुं चतुर्थः स्तम्भः स्थापितः। तत्र तत्तत् विभक्तिं प्रति सूत्रं लिखितम् अस्ति। उदाहरणार्थं द्वितीयं पश्यन्तु। कर्मकारकं। कर्म इति पदस्य कः अर्थः? कर्तुरीप्सिततमं कर्म इति सूत्रम्। अस्तु, कर्मपदं किम् इति ज्ञातम्। इदानीं का विभक्तिः? तत्र द्वितीया विभक्तिः इति लिखितं। तत्र किं सूत्रं प्रमाणम् इति पृष्टे सति कर्मणि द्वितीया इति एकं सूत्रम् अस्ति।
अपरमपि सूत्रम् अस्ति अकथितं च इति। अत्र सूत्रद्वयस्य एव स्थूलरूपेण उल्लेखः कृतः इत्युक्ते बोल्ड् कृतः कर्तुरीप्सिततमं कर्म कर्मणि द्वितीय इति। यतोहि एते द्वे सूत्रे एव अस्माभिः ह्यः पठिते। अन्यानि सूत्राणि अवशिष्टानि सन्ति। तानि सूत्राणि अद्य यावत् शक्यं वयं पठामः। अस्तु, अत्र किञ्चित् अवसानं भवतु, विरामः भवतु। प्रश्नः, कोऽपि प्रश्नः अस्ति वा? कोऽपि प्रष्टुम् इच्छति वा? नमस्ते महोदय। महोदय, अस्माकं पुस्तके दुह् याच् पच् दण्ड् दण्ड रुधि प्रचि चीभ्रू इति एतावत् धातुः अस्ति खलु। there is something that is different for these things. आमां, तद् पेज् नम्बर् 4 मध्ये किल? आम्, तत्र अकथितं च इति एकं सूत्रम् अस्ति। अत्र संक्षेपेण वदामि। किम् इत्युक्ते द्विकर्मकः धातुः इति प्रायः भवत्या श्रुतः पूर्वं। ये धातवः कर्मद्वयम् अपेक्षन्ते ते धातवः द्विकर्मकाः इति उच्यन्ते। तेषु प्रच्चि इति एकम् अस्ति किल? दुह् याच् पच् दण्ड् रुधि प्रच्चि इति एकं तत्र दृश्यते वा? अहम् एकं वाक्यं वदामि। अहं रामकृष्णः इति कस्यचन नाम इति भवन्तः चिन्तयन्तु। अहं रामकृष्णं गणितप्रश्नं पृच्छामि। अहं रामकृष्णं गणितप्रश्नं पृच्छामि। अत्र 4 पदानि। पृच्छामि इति क्रियापदं, तदेव पृच्छ धातुः, तदेव अत्र आवल्यां प्रच्चि इति पदेन सूचितं। पृच्छति, पृच्छामि। इदानीं पृच्छामि इति क्रियापदस्य अस्मिन् वाक्ये कति कर्मपदानि सन्ति? 2 पदे स्तः। रामकृष्णं पुनश्च गणितप्रश्नम्। ओके। एवमेव दण्ड इति तत्र अपरः धातुः दृश्यते। अहं चोरः अस्ति। अहं चोरं 100 दण्डयामि। अहं चोरं 100 दण्डयामि इत्यपि प्रयोगः अस्ति। इत्युक्ते अहं चोरस्य सकाशात् 100 रूप्यकाणि फैन् दण्डरूपेण स्वीकरोमि इति। कश्चन आरक्षकः स्यात्, पोलिस्। तत्र किं वाक्यं? रक्षकः चोरं 100 दण्डयति। एवमेव याच् धातुः अस्ति। याच् नाम so for like both of them, it is going to be in like द्वितीया विभक्ति चोरं। पदद्वयस्यापि कर्मसंज्ञा भवति। किन्तु अत्र प्रश्नः कदा इति। केवलम् एतेषां धातूनां प्रयोगे कर्मद्वयं भवति वा इति चेत् उत्तरमस्ति न। अकथितं च इति सूत्रमस्ति। अकथितं नाम न कथितं। किं न कथितं? यदि अन्याः विभक्तयः तत्र वृत्ति वाक्यमस्ति किल भगिनी? अपादान नाम पंचमी विभक्तिः। अपादानादि आदिपदेन अपादान, संप्रदान, अधिकरण इति एतानि सर्वाणि कारकाणि स्वीकर्तव्यानि। अपादानादि विशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति। यदि अपादानकारकं न इष्टं, यदि संप्रदानकारकं न इष्टं, यदि अधिकरणकारकं न इष्टं, तदा तत्कारकं कर्मसंज्ञं प्राप्य
द्वितीया विभक्तिं प्राप्नोति। पुनः तदेव उदाहरणं वदामि। अहं रामकृष्णं गणितप्रश्नं पृच्छामि इति पदम् अस्ति। यदि अत्र विवक्षा संप्रदानम् अस्ति चेत् अहं रामकृष्णाय गणितप्रश्नं पृच्छामि इति साधु। अहं रामकृष्णाय गणितं पृच्छामि इत्यपि साधु, किन्तु यदि संप्रदानस्य विवक्षा नास्ति चेत् अहं रामकृष्णं गणितप्रश्नं पृच्छामि इति कर्मसंज्ञां प्राप्य द्वितीया विभक्तिः विहिता। एवमेव दण्डम्। अहं रक्षकः अथवा सैनिकः चोरात् 100 दण्डयति इत्यपि साधुप्रयोगः एव। तत्र अपादानकारकम् पंचमी ओके। इदम् अपादानकारकस्य अहं तत्र कः विवक्षाभेदः इति निरूपयामि। इदानीं कश्चन चोरकार्यं कृतवान्, तस्य कृते दण्डः विहितः, स च दण्डः 100 रूप्यकाणि। अतः फैन् यार मेल बीಳ್ತು? ಕಳ್ಳನ ಮೇಲೆ ಬೀಳ್ತು। ಫೈನ್ ಯಾರ್ ಕಟ್ಟಬೇಕು? ಕಳ್ಳ ಆದ್ರೂ ಕಟ್ಬೋದು। ಇವಾಗ ಕಳ್ಳ ಮೈನರ್ ಅಂತ ಯೋಚನೆ ಮಾಡಿ। ಮೈನರ್ ಅಂದ್ರೆ 18। ಇವಾಗ ಕಳ್ಳ ಬಿಟ್ಬಿಡಿ, ಯಾರೋ ಸ್ಕೂಟರ್ ಹೆಲ್ಮೆಟ್ ಹಾಕೊಂಡು ಹೆಲ್ಮೆಟ್ ಆಗದೆ ಓಡಿಸ್ತಾ ಇದ್ದ, ಅವನು ಚಿಕ್ಕ ಮಗು, 18 ಇಂತ ಕಮ್ಮಿ। ಈಗ ಫೈನ್ ಯಾರ ಮೇಲೆ ಬೀಳ್ಬೇಕು? ಹುಡುಗನಿಗೆ ಹಾಕ್ಬೇಕು, ಹುಡುಗನ ಅಪ್ಪನಿಂದ ಇಸ್ಕೋಬೇಕು। ಇವಾಗ ಅದೇ ನಮ್ದು ವಿವಕ್ಷಾ ಭೇದ ಅಂತ। ಇವಾಗ ನಮ್ದು ಫೈನು ಹುಡುಗನ್ಗೆ ಹಾಕಿದಾರು ಅಂದ್ರೆ ಆರಕ್ಷಕಃ ಬಾಲಂ 100 ದಂಡಯತಿ, ಆರಕ್ಷಕಃ ಬಾಲಾತ್ 100 ದಂಡಯತಿ। ಫಸ್ಟ್ ವಾಕ್ಯ ಏನಂದ್ರೆ ಫೈನು ಹುಡುಗನ್ ಮೇಲೆ ಹಾಕಿದಾನೆ ಪೊಲೀಸವನು ಅಂತ। ಎರಡನೇ ವಾಕ್ಯದ ವಿವಕ್ಷಣೆ ಅಂದ್ರೆ 100 ರೂಪಾಯಿ ಫೈನು ಹುಡುಗನಿಂದಾನೇ ಈಸ್ಕೊಂಡ ಆರಕ್ಷಕ ಅಂತ। ಅಂದ್ರೆ ಅಪ್ಪ ಬಂದ್ ಕಟ್ಟಿಲ್ಲ ಅಂತ, ನೀನ್ ಮಾಡಿದ ತಪ್ಪು ನೀನೇ ಕಟ್ಟೋ, ನೀನೇನಕ್ಕೋ ನೀನ್ ಮೈನರ್ ಅಂತ ನಿನ್ನ ಅಪ್ಪನ ಹತ್ರ ಇಸ್ಕೋಬೇಕಾ ನಾನು? ನೀನೇ ಕಟ್ಟೋ। ವಿವಕ್ಷಾ ಭೇದ, ವಿವಕ್ಷ ಅಂದ್ರೆ ನಾವೇನ್ ವಕ್ತುಂ ಇಚ್ಛಾ ವಿವಕ್ಷ, ನಾವೇನ್ ಹೇಳ್ಬೇಕಂತ ಇದ್ದೀವೋ, ಸೊ ಆ ಒಂದು ವಿವಕ್ಷ ಇಲ್ದಿರುವಾಗ ನಾವು ಕರ್ಮಸಂಜ್ಞಾ ಹಾಕಿ ದ್ವಿತೀಯ ವಿಭಕ್ತಿ ಪ್ರಯೋಗವನ್ನ ಮಾಡ್ಬೋದು ಅಂತ। ಅಕಥಿತಂ ಅಂದ್ರೆ ಅದೇ, ಏನ್ ಹೇಳಿಲ್ಲ ಅಂದ್ರೆ ಬೇರೆ ಕಾರಕ ವಿವಕ್ಷ ಇಲ್ಲ, ಅದಕ್ಕೋಸ್ಕರ ನಾನು ಬೇರೆ ಕಾರಕದ ವಿವಕ್ಷ ಇಲ್ಲ ಅಂದ್ರೆ ಡಿಫಾಲ್ಟ್ ಕಾರಕ ಕರ್ಮಸಂಜ್ಞಾ। ಯಾದಕ್ಕೆ? ಈ ಒಂದು ಧಾತುಗಳಿವೆ, ಎಲ್ಲೆಲ್ಲಿ ದ್ವಿಕರ್ಮಕ, ಎಲ್ಲೆಲ್ಲಿ ಕರ್ಮದ್ವಯಂ ಅಪೇಕ್ಷಿತಂ ಭವತಿ, ಅದ್ರದೊಂದು ಆವಲಿ, ಅದನ್ನ ದ್ವಿಕರ್ಮಕಾಃ ಧಾತವಃ ಅಂತ ಒಂದು ಆವಲಿ ಮಾಡಿದ್ದಾರೆ, ಪ್ರಸಿದ್ಧಾಃ ದ್ವಿಕರ್ಮಕಾಃ ಧಾತವಃ। ದ್ವಿಕರ್ಮಕಃ ಅಂತ ಬಂದಾಗ ಒಂದೊಂದು ಕರ್ಮಪದ ಇರುತ್ತಲ್ಲ, 2 ಕರ್ಮಪದ ಇರುತ್ತಲ್ವಾ ಅಲ್ಲಿ, ಅದು ಬೇರೆ ಬೇರೆ ಸೂತ್ರಗಳಿಂದ ಕರ್ಮಪದಗಳಾಗಿರ್ಬೋದಾ ಅಂತ? ಇಲ್ಲ, ಅದು ಬೇರೆ ಸೂತ್ರದಿಂದ ಸಂಪ್ರದಾನನೋ ಅಧಿಕರಣನೋ ಇಲ್ಲ ಅಪಾದಾನನೋ ಕಾರಕವನ್ನು ಸ್ವೀಕರಿಸಬಹುದು. ಬಟ್ ಆ ಸೂತ್ರ ಪ್ರಯೋಗ ಮಾಡದೆ ಸುಮ್ಮನೆ ಇದ್ದಾಗ ಆವಾಗ ಡಿಫಾಲ್ಟ್ ಈ ಸೂತ್ರ ಬಲದಿಂದ ಅಕಥಿತಂ ಚ, ಕಥಿತಂ ಅವಾಗ ಮಾತ್ರ ಬರೋದು, ಬೇರೆ ಸೂತ್ರಗಳು ಹಾಕಿದ್ರೆ ಅವಾಗ ಬರಲ್ಲ ಅಲ್ವಾ? ಬೇರೆ ಸೂತ್ರಗಳ ಅನ್ವಯ ಮಾಡ್ಕೊಂಡ್ರೆ ಆ ವಿಭಕ್ತಿ ಬರುತ್ತೆ. ಸಂಪ್ರದಾನ ಸೂತ್ರ ಅಭಿಪ್ರಾಯ ತಗೊಂಡು ಬಾಲಾಯ ಪ್ರಶ್ನಂ ಪೃಚ್ಛತಿ, ಛಾತ್ರಾಯ ಪ್ರಶ್ನಂ ಪೃಚ್ಛತಿ ಅಂತ ಆ ಒಂದು ಕಾರಕ ಅರ್ಥ ಮನಸ್ಸಲ್ಲಿ ಇಟ್ಕೊಂಡು ಪ್ರಯೋಗ ಮಾಡಿದ್ರೆ ಚತುರ್ಥಿ ವಿಭಕ್ತಿ. ಆ ಒಂದು ಕಾರಕ ಮನಸ್ಸಲ್ಲಿ ಇಟ್ಕೊಂಡಿಲ್ಲ ಅಂದ್ರೆ ಡಿಫಾಲ್ಟ್ ಅಕಥಿತಂ, ಆ ಕಾರಕ ಹೇಳಿಲ್ಲ, ಅಕಥಿತಂ ನ ಕಥಿತಂ, ತತ್ ಕಾರಕಂ ನ ಕಥಿತಂ ತರ್ಹಿ का विभक्ति यदि तत्कारकं संप्रदान कारकं न कथितं चेत डिफॉल्ट कारकं किम्? अस्तु अकथितं कर्मसंज्ञा द्वितीया भवति।
ಅಂದ್ರೆ ವಿವಕ್ಷೆ ಇದ್ರೆ, ಅಂದ್ರೆ ಅದನ್ನೇ ಹೇಳೋ ವಿವಕ್ಷೆ ಇದ್ರೆ ಆ ವಿಭಕ್ತಿಗೆ ಹೋಗುತ್ತೆ. ಅದನ್ನ ಹೇಳಕ್ಕೆ ಇಷ್ಟ ಇಲ್ಲ, ವಿವಕ್ಷ ನಾಸ್ತಿ ಚೇತ್ ಏವ ಅಕಥಿತಂ ಸ್ವೀಕೃತ್ಯ ದ್ವಿತೀಯ ವಿಭಕ್ತಿ ಭವತಿ. सम्यक् सम्यक् अवगतं, तदेव तात्पर्यमस्ति। ओके महोदय, थैंक यू। अग्रे गच्छामः। एवं कारणकारकम् इत्यस्य सूत्रमस्ति साधकतमं कारणं तृतीया विभक्तिः। केन हेतुना तृतीया विभक्तिः? कर्तृकरणयोः तृतीया। पुनश्च अत्र उपपदविभक्तिः अपि अस्ति, उपपदमाश्रित्य तृतीया विभक्तिः। सहयुक्ते अप्रधाने इति एकं सूत्रमस्ति। संप्रदानकारकमाश्रित्य कर्मणा यम् अभिप्रैति स संप्रदानम्। ಅಂದ್ರೆ ಸಂಪ್ರದಾನಕಾರಕಸ್ಯ ಕಃ ಅರ್ಥಃ, ತಸ್ಯ ಕಾರಕಸ್ಯ ಕಃ ಅರ್ಥಃ इति अनेन सूत्रेण ज्ञायते। यदि संप्रदानकारकं तर्हि चतुर्थी विभक्तिः। अत्र मया किं दुष्टं सूत्रं लिखितवान्। अत्र किं सूत्रं भवेत्? चतुर्थी संप्रदाने इति भवेत्। चतुर्थी संप्रदाने सूत्रस्य संख्या अस्ति 2, 3, 13। संप्रदानकारकम् अस्ति चेत् तत् चतुर्थी विभक्तिः इति अत्र कथितम्। एवमेव अपादानकारकम् अस्ति। अत्रापि अहं किं कर्तृकरणयोः तृतीया अपादानकारकम् अहं कापी पेस्ट दोषं कृतवान्। ध्रुवम् अपाये धिकरणम्। क्षम्यताम्, अपादानकारकम्। अपादानं सूत्रसङ्ख्याम् अपरं पश्चात् लिखामि, अधुना समयस्य व्यर्थता मास्तु। अपादाने पंचमी इति अपरं सूत्रमस्ति। एवमेव अधिकरणकारकम् आधारः, अधिकरणं नाम आधारः। सप्तम्यधिकरणे इति सप्तमी विभक्तिं बोधयति। एतत् सर्वम् उक्त्वा शेषे षष्टि इति आदौ इल्ल अंद्रे षष्टि। ಅದು ಕರ್ಮಕಾರಕಮಲ್ಲ, ಕರ್ತೃಕಾರಕಮಲ್ಲ, ಕರಣಕಾರಕಮಲ್ಲ, ಅಪಾದಾನಕಾರಕಮಲ್ಲ, ಸಂಪ್ರದಾನಕಾರಕಮಲ್ಲ, ಅಧಿಕರಣಕಾರಕಂ ಅಲ್ಲ, ಶೇಷೇ ಷಷ್ಠಿ. ಇನ್ ಯಾವುದು ರಿಲೇಶನ್ಶಿಪ್ ಇಲ್ಲ ಅಂದ್ರೆ ಶೇಷೆ ಅಂದ್ರೆ ರಿಮೈಂಡರ್. ಡಿವಿಷನ್ ಅಲ್ಲೂ ಗಣಿತಶಾಸ್ತ್ರದಲ್ಲಿ ಶೇಷಃ ಲೆಫ್ಟ್ ಓವರ್, ಅವಶಿಷ್ಟಃ ಅವಶೇಷಃ, ಶೇಷೇ ಷಷ್ಠಿ ಅಂತ ಇಲ್ಲೊಂದು ಸೂತ್ರ ಇದೆ. ಅಸ್ತು, ಅದ್ಯ स्वतन्त्रः कर्ता इति एकं कारकम् अस्ति अस्माकं ग्रन्थे। तत्र पुटसंख्या अस्ति 5। अत्र वृत्तिः का? क्रियायां स्वातन्त्र्येण विवक्षितः अर्थः कर्ता स्यात्। क्रियायां स्वातन्त्र्येण विवक्षितार्थः कर्ता, विवक्षितार्थः इति अत्र विवक्षितार्थः कर्ता स्यात् इति वृत्ति। ಏನಿದ್ರ ಅರ್ಥ? ಕ್ರಿಯಾ ಸಿದ್ಧ್ಯರ್ಥಂ ಕಾಚಿತ್ ಕ್ರಿಯಾ ಅಸ್ತಿ, ತಸ್ಯಾಹ ಕ್ರಿಯಾಯಾಹ ಸಿದ್ಧ್ಯರ್ಥಂ, ತಸ್ಯಾಹ ಕ್ರಿಯಾಯಾಹ ಫಲಪ್ರಾಪ್ತ್ಯರ್ಥಂ ಪ್ರಾಧಾನ್ಯೇನ ಸ್ವಾತಂತ್ರ್ಯೇಣ ವಿವಕ್ಷಿತಂ ಕಾರಕಂ ಕರ್ತೃಸಂಜ್ಞಕಂ ಭವತಿ। ಕಿಮಿದಂ ಸ್ವಾತಂತ್ರ್ಯೇಣ ಪ್ರಾಧಾನ್ಯೇನ ಇತ್ಯುಕ್ತೆ ಬಹೂನಿ ಸಾಧಕಾನಿ ಸಂತಿ, किन्तु यदि कर्ता न भवति तानि साधकानि निरर्थकानि। बालकः क्रीडति, कन्दुकम् अस्ति, बैट् अस्ति, क्रीडाङ्गणम् अस्ति, सर्वम् अस्ति, किन्तु यदि बालः एव नास्ति तर्हि अन्यानि साधकानि व्यर्थानि। तदेव स्वतन्त्रता, स्वतन्त्रता इति उच्यते। प्राधान्यं नाम अत्र स्वतन्त्रता इति अर्थः अस्माभिः स्वीकर्तव्यः। अत्र एकम् उदाहरणं। ग्रन्थे चैत्रः तण्डुलं पचति इति लिखितम्। अहं किञ्चित् परिवर्तनं कृतवान्। मम अभिप्रायः कः इति भवन्तः ज्ञास्यन्ति। अधुना तावत् चैत्रेण तण्डुलः पच्यते इति वाक्यं स्वीकुर्मः। अत्र किं क्रियापदम् अस्ति? पचति, पाचनक्रिया। पच्यते, पच्यते इति अस्ति। अत्र मम पत्रे लिखितम् उदाहरणे, लिखिते उदाहरणे पच्यते इति क्रियापदम् अस्ति।
तर्हि पच्यते अत्र पाकादिक्रियारूपायां ग्रन्थे यद्वाक्यमस्ति तदेव अत्र मया लिखितं विक्लित्ति अनुकूलव्यापाररूपायां क्रियायां स्वातन्त्र्येण विवक्षितः चैत्रः कर्तृसंज्ञकः स्यात् धात्वर्थव्यापाराश्रयः कर्ता। अस्य वाक्यद्वयस्य कः अर्थम् इत्युक्ते पच्यते इति क्रियापदम् अनया क्रियया फलं यदिष्यते तद् विक्लित्तिः। विक्लित्तिः नाम मृदुत्वम्। एषा विक्लित्तिः तण्डुले सिद्ध्यति इति तण्डुलपदस्य कर्मसंज्ञा। अत्र क्रियापदेन अभिहितम् इति कृत्वा कर्मपदात् प्रथमा विभक्तिः विहिता अस्ति। पच्यते अत्र ते इति आख्यातप्रत्ययः। अत्र क्रियापदेन किं किम् अभिहितम् अस्ति? कर्मविषये उच्यते, वचनविषये उच्यते, किन्तु कर्तृविषये किमपि न उच्यते। अस्य निरूपणं ह्यः अस्माभिः विस्तरेण कृतं, तदेव संक्षेपेण अत्र कथ्यते। अत्र क्रियापदेन अभिहितं कर्मपदम् अभिहितम् इति कृत्वा कर्मपदात् प्रथमा विभक्तिः। अस्याः क्रियायाः व्यापाराः के? पात्रे तण्डुलस्य स्थापनं, पात्रं जलेन पूरणीयं, पात्रं चुल्यां स्थापनीयम्, अग्निप्रज्वालनम्, एताः अन्तर्भूताः क्रियाः एव व्यापाराः। एतान् सर्वान् व्यापारान् कः करोति? कर्ता एव करोति। व्यापारस्य आश्रयः कः भवति? कर्ता। यदि कर्ता व्यापारान् न करोति तर्हि पात्रस्य, तण्डुलस्य, चुल्याः, जलस्य, अग्नेः किमपि न प्रयोजनं। ते तथैव तिष्ठन्ति। यावत् कर्ता न प्रवर्तेत तावत् अन्यानि साधकानि तथैव तिष्ठन्ति। स्वतन्त्रः कर्ता, कर्ता एव कार्यस्य आरम्भं कुर्यात्। पचनक्रियायां स्थाली, महानसः, महानसः नाम पाकशाला, अग्निः, ओदनः, चैत्रः इत्यादि भिन्नानि साधनानि आवश्यकानि। एतेषु चैत्रः इति प्रधानकारकम्, यतः चैत्रः एव अन्यानि साधनानि उपयुज्य पचनक्रियां करोति। किञ्च चैत्रस्य अनुपस्थितौ यदि चैत्रः न भवति तर्हि अन्यानि साधकानि स्वयं पचनक्रियां कर्तुं नैव समर्थानि सन्ति। अतः अत्र चैत्रस्य पचनक्रियायाः सन्दर्भेण प्रधानत्वं, स्वतन्त्रत्वं स्वीकृत्य तस्य प्रकृतसूत्रेण, अधुना चर्च्यमानेन सूत्रेण कर्तृसंज्ञा भवति। चैत्रः एव कर्ता इति सिद्धम्। चैत्रः कर्ता इति सिद्धं वा अस्माकं कृते? दिस् आर्ग्युमेंट या ರೀತಿ ನಿರೂಪಣ ಮಾಡ್ತಾ ಇದ್ದಾರೋ ನಮಗೆಲ್ಲ ಗೊತ್ತು. ಚೈತ್ರೇಣ ತಂಡುಲಃ ಪಚ್ಯತೆ ಅಂದ್ರೆ ಚೈತ್ರಾನೇ ಕರ್ತ ಅಂತ ನಮಗೆಲ್ಲರಿಗೂ ಗೊತ್ತು. ಬಟ್ ಇಲ್ಲೊಂದು ಒಂದು ಒಂದು ಸ್ಟೈಲ್ ಅಲ್ಲಿ ನಿರೂಪಣೆ ಮಾಡ್ತಿದ್ದಾರೆ. ಏಷಾ ಪ್ರಕ್ರಿಯಾ ಅವಗತವಾ ಇತಿ ಮಮ ಪ್ರಶ್ನಃ. तर्हि चैत्रः एव कर्ता इति सिद्धम् अस्माकं कृते। अधुना यदि चैत्रः एव कर्ता तर्हि का विभक्तिः विधातव्या? तत्र सूत्रमस्ति कर्तृकरणयोः तृतीया इति। अनेन सूत्रेण तृतीयायाः प्रयोगं कृत्वा चैत्रेण तण्डुलः पच्यते इति प्रयोगः सिद्ध्यति। कथं चैत्रः कर्ता? कर्तृपदस्य का विभक्तिः इति अंशद्वयम् अस्माभिः अधुना अवलोकितम्। प्रश्नस्य अवकाशः। महोदय, टेक्स्ट बुक मध्ये चैत्रः तण्डुलं पचति इति अस्ति। चैत्रः प्रथमा विभक्ति भवति खलु, तृतीया विभक्ति न आगच्छति खलु तत्र? अस्तु, साधु प्रश्नः। तमेव प्रश्नम् अहम् अग्रे उत्थापितवान्। अत्र तमेव प्रश्नं लिखितवान्। भवान् चैत्रेण तण्डुलः पच्यते इति वाक्यं लिखित्वा निरूपितवान्।
ग्रन्थे तु चैत्रः तण्डुलं पचति, चैत्रः इत्यत्र प्रथमा विभक्तिः अस्ति। किमर्थम् एवं भवान् कृतवान्? अत्र प्रथमा विभक्तिः अस्ति, भवतः करपत्रे तृतीया विभक्तिः अस्ति, किमर्थम्? अस्तु, तदेव तमेव प्रश्नम् अत्र अहं लिखं। तर्हि चैत्रः तण्डुलं पचति इत्यत्रापि चैत्रः एव कर्ता, किन्तु तृतीया विभक्तिः नास्ति, कुतः इत्येव किल भवत्याः प्रश्नः? आम् सर। इदानीं यदि एवं स्वीकुर्मः वाक्यं, किं चैत्रः तण्डुलं पचति इति वाक्यं स्वीकुर्मः। अत्र क्रियापदम् अस्ति पचति, पचति इति क्रियापदम्। अत्र अभिहितं वा अनभिहितं वा कर्मपदस्य विषये? अभिहितं। कर्मपदस्य विषये अनभिहितं वा अभिहितं वा? कर्मपदस्य विषये अनभिहितम्। अनभिहितम्। अभिहितम्। अनभिहितत्वात्। अनभिहितम्। अत्र कर्मपदस्य विषये किमपि न उच्यते इति कारणं तण्डुलम्। एकनिमिषं, विमानम् आकाशे नयते। अनभिहितत्वात्, अनभिहितत्वात्, अनभिहिते कर्मणि द्वितीया इति सूत्रम्। इत्युक्ते कर्मपद विषये न वदति, अतः कर्मपदं द्वितीया विभक्तिं स्वीकरोति। स्पष्टं किल तत्? तण्डुलम्। तर्हि क्रियापदं कर्तृविषये वदति वा? कर्तृविषये वदति। कर्तृविषये अभिहितं, कर्मपदस्य विषये अनभिहितं। तथापि अत्र प्रथमा विभक्तिः, तर्हि पचति इति अत्र कर्ता न, तर्हि क्षम्यतां, तर्हि चैत्रः इति अत्र कर्ता न। यतोहि इदानीम् अत्र अपरम् एकं वाक्यं लिखामि। अन्यस्मिन् ग्रन्थे अहम् एतम् उत्तमं वाक्यं दृष्टवान्। बालकः जलम् उदकं पिबति। अन्यस्मिन् ग्रन्थे अष्टाध्यायी प्रवेशाख्ये ग्रन्थे एतं वाक्यं दृष्टवान्। किम् इदं वाक्यं? बालकः जलम् उदकं पिबति। कः अर्थः अस्य वाक्यस्य? बालकः जलं पिबति इत्येव। तर्हि पदद्वयम् अस्ति, द्वयोः अपि पदयोः अर्थः समानः। उदकं नाम जलं, जलं नाम उदकं। तर्हि दोषः किल? अनावश्यकं किल? द्वितीयं पदम् अनावश्यकं किल? अङ्गीकुर्वन्ति वा? बालकः जलं पिबति अथवा बालकः उदकं पिबति। एकेन पदेन यदि वयं वक्तुं शक्नुमः तर्हि द्वितीयस्य पदस्य प्रयोगः व्यर्थः। द्विरुक्तिः अनपेक्षिता। द्विरुक्तिः नाम द्विवारम् उक्तिः। द्विरुक्तिः अनपेक्षिता। बालकः जलं पिबति वा वदतु, बालकः उदकं पिबति वा वदतु। बालकः जलम् उदकं पिबति इति द्विवारं कथनेन किमपि विशेषप्रयोजनं नास्ति, कन्फ्यूजन् एव भवति। अतः एकस्य पदस्य निराकरणम् एव साधु। बालकः जलं पिबति अथवा एवं लिखामि, उदकं पिबामि। तदेव अत्र उच्यते। पाचकः, क्षम्यतां, चैत्रः तण्डुलं पचति। अत्र पचति इति क्रियापदं कर्तारं बोधयति। कर्तारं बोधयति। यदि कर्तारं बोधयति तर्हि पुनः अपरं कर्तृपदम् अपेक्षितं वा? जलम् उदकं पिबति इति द्विवारं न अपेक्षितं। तर्हि तथैव पचति इति क्रियापदं कर्तारं बोधयति। तर्हि पुनः कर्तृपदम् अपेक्षितं वा? न अपेक्षितम्। अतः अस्माभिः
अत्र तृतीया विभक्तेः प्रयोगः न कृतः। कर्तृकरणयोः तृतीया, कर्ता अस्ति चेदेव तृतीया। इदानीं सः एव प्रश्नः, समाधानमेव न प्राप्तम्। तर्हि केन सूत्रेण चैत्रपदात् प्रथमा विभक्तिः विहिता इति एव भवतां मनसि एषः प्रश्नः अस्ति वा? कस्मिन् अर्थे यदि कर्तृर्थः नास्ति चैत्रपदस्य, तर्हि कस्मिन् अर्थे चैत्रपदात् प्रथमा विभक्तिः प्रयुक्ता इति प्रश्नः अस्ति वा? तस्य उत्तरम् अस्ति अस्मिन् सूत्रे। प्रथमा विभक्तिः कस्मिन् अर्थे विधीयते नाम प्रातिपदिकार्थ लिंग परिमाण वचनमात्रे प्रथमा इति एतत् सूत्रम् अस्माकं ग्रन्थे अपि अस्ति। किन्तु अस्य सूत्रस्य प्रतिपादनम् अहं किञ्चित् भिन्नरूपेण कृतवान्, इतोपि सरलरूपेण। ग्रन्थे अस्माकं पाठ्यक्रमग्रन्थे यद् लिखितं तत्र अहमपि किञ्चित् क्लेशम् अनुभवामि, अतः अन्यस्मात् ग्रन्थात् विषयान् स्वीकृत्य अहम् अत्र किञ्चित् लिखितवान्। एतद् वाक्यं तु अस्माकं ग्रन्थे यदस्ति, अस्य सूत्रस्य विवरणं प्रातिपदिक अर्थमात्रे लिङ्गमात्रादाधिक्ये परिमाणमात्रे संख्यामात्रे च प्रथमा स्यात्। यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन भानं सः प्रातिपदिकार्थाधिक्ये इति वाक्यद्वयं लिखितं। मया पुनः पुनः चिन्तनीयम् अत्र कः अर्थः अस्ति इति। अतः अहम् अन्यं ग्रन्थम् आश्रित्य अस्य सूत्रस्य अवगमनार्थं वाक्यानि लिखितवान्। पुनः स्पष्टीकरोमि। प्रथमा विभक्तिः कस्मिन् अर्थे विधीयते? कर्तृर्थे तृतीया विभक्तिः इति विचारः अस्माकं मनसि स्पष्टं भवतु। तर्हि प्रथमा विभक्तेः किं प्रयोजनम्? उत्तरम् अस्ति प्रथमा विभक्तिः, अत्र सर्वं रेड् मध्ये भवतु, अहं न चेञ्ज् न कृतवान्। अस्तु, प्रथमा विभक्तिः यस्मात् प्रातिपदिकात् विधीयते तस्य अर्थमेव बोधयति, न तु कर्तृर्थं वा कर्मार्थं वा। चैत्र इति पदस्य कः अर्थः? कर्तुः। केवलं चैत्र इति वदामि। सः किमपि कार्यं करोति तर्हि सः कर्ता। चैत्र, केवलं चैत्र इति वदामि चेत् नामपदम् उत्तमं। तत्तु केवलं नामपदं, कस्यचन जनस्य नाम इत्येव चैत्रपदस्य अर्थः। सः एव अर्थः अस्माभिः स्वीकर्तव्यः, सः कर्ता इति न स्वीकर्तव्यः। तर्हि कर्ता अस्ति इति क्रियापदं वदति एव, तस्य कर्तुः नाम चैत्र। पुनः वदामि, पचति इति क्रियापदं कर्तारं बोधयति, इत्युक्ते कश्चन कर्ता अस्ति। प्रथमा विभक्त्यां चैत्रः इति पदस्य प्रयोगः कृतः। तेन अस्माकं किं ज्ञानं भवति? ओ, कश्चन कर्ता अस्ति, तस्य नाम चैत्र इति। इतोपि स्पष्टं भवति। चैत्रः इत्यत्र चैत्रः तण्डुलं पचति इत्यत्र अस्मिन् वाक्ये प्रथमा विभक्तिः चैत्र इति प्रातिपदिकात्। चैत्र इति प्रातिपदिकं, चैत्र इति प्रातिपदिकस्य कः अर्थः? अयं कश्चन संज्ञाशब्दः, नामवाचकः शब्दः। अस्य शब्दस्य प्रवृत्तिनिमित्तं संज्ञा एव। किमर्थम् अस्य शब्दस्य प्रयोगः कृतः इत्युक्ते संज्ञार्थम् अस्य शब्दस्य प्रयोगः कृतः। चैत्रः तण्डुलं पचति, कश्चन कर्ता अस्ति, तस्य कर्तुः नाम किं? संज्ञा किं? चैत्र। तदर्थं प्रथमा विभक्तिः, नामसूचनार्थं प्रथमा विभक्तिः। अन्यानि उदाहरणानि, पाचकः पचति। इदानीं
पाचकः इति पदस्य कः अर्थः? पाचकः इति पदस्य कः अर्थः? पचनक्रिया करोति इति। यः पचनक्रियां करोति सः पाचकः। क्रीडकः इति पदस्य कः अर्थः? क्रीडनक्रिया करोति इति। यः क्रीडनक्रियां करोति सः क्रीडकः। एवमेव यः पचति सः पाचकः। पाचक इति क्रियावाचकः शब्दः। पाकक्रियायाः कर्ता एव कश्चन पाचकः भवति। अतः अस्य शब्दस्य प्रयोगे निमित्तम् अस्ति क्रिया। अतः पाचकशब्दस्य प्रवृत्तिनिमित्तं क्रिया। प्रातिपदिकार्थे प्रथमा विभक्तिः। इदानीम् एतत् प्रातिपदिकम् अत्र अचिरात् ज्ञायते। एतत् प्रातिपदिकं चतुर्षु अर्थेषु भवति। एतत् प्रातिपदिकं यदि उच्यते चतुर्षु अर्थेषु भवति। तत्र के ते चत्वारः अर्थाः नाम संज्ञा, क्रिया, गुणः, जातिः इति यत्किमपि प्रातिपदिकं भवन्तः वदन्तु। इदानीं वदन्तु एतेषु चतुर्षु एव तत् प्रातिपदिकम् अन्तर्भवति। यत्किमपि प्रातिपदिकं भवन्तः चिन्तयन्तु। राम इति प्रातिपदिकं कुत्र अन्तर्भवति? संज्ञा भवति। अयोध्या संज्ञा भवति। मनोज संज्ञा भवति। अक्षरं गिरिनगरे अक्षरं संज्ञा भवति। चालकः क्रिया भवति। पाचिका क्रिया। अस्तु। उत्तमः बालः गुणः। उत्तम इति पदं गुणः, बाल इति पदं जातिः। संज्ञा। बाल इति संज्ञा न। बालस्य नाम किशोर अस्ति चेत् संज्ञा। बाल इति जातिः। जातिः इत्यस्य कः अर्थः? यस्य बालत्वम् अस्ति सः बालः। यस्मिन् बालत्वम् अस्ति सः बालः। बालः इति पदं वृद्धेषु वयं प्रयोगं कुर्मः वा? कश्चन वृद्धः अस्ति चेत् किं वयं तं बालम् इति आह्वयामः? नैव। यतोहि बालत्वं तस्मिन् नास्ति, वृद्धत्वं तस्मिन् अस्ति। साधारणः धर्मः इत्येव जातिः पदेन ज्ञायते। ब्राह्मण जातिः इत्युक्ते ब्राह्मणत्वम् इति साधारणः धर्मः अस्ति। लेखनी यस्मिन् पदार्थे लेखनी लेखकः इति क्रिया। लेखनी नाम यस्मिन् पदार्थे लेखनीत्वम् अस्ति सः पदार्थः लेखनी। इदानीं मम हस्ते कूपी अस्ति। अहं वदामि वा एतत् लेखनी इति? लेखनी धर्माः, लेखन्याः केचन धर्माः भवन्ति। सम् फीचर्स्, ते धर्माः अत्र सन्ति वा, अत्र दृश्यन्ते वा? नैव। किन्तु कूप्याः केचन धर्माः भवन्ति। जलरक्षणार्थं कश्चन आकारः, जलपानार्थं तत्र किञ्चन मुखं, पिदानार्थम् अपरः कश्चन भागः इति कूपी। बहुविधाः कूप्यः सन्ति। ताः सर्वाः अपि कूपीपदेन व्यवहारः क्रियते। यतोहि कूपित्वम् इति यः धर्मः, मनुष्येषु मनुष्यत्वं कश्चन अस्ति, दुष्टजनः अस्ति, सः सर्वदा अन्यान् मारयति। किं वयं तं मानवः इति वयं मन्यामहे किं? नैव, सः राक्षसः इति वदामः। किमर्थं सः मानवः न? मनुष्यता नास्ति इति। तस्मिन् मनुष्यत्वं नास्ति। मनुष्यत्वं नाम दया, सहना, सद्गुणाः, उत्तमचिन्तनं। किन्तु राक्षसत्वं तस्मिन् अस्ति इति। रावणः राक्षसः, रामः देवः, हनुमान् भक्तः, सीता भार्या। अत्र जातिभेदाः, धर्मभेदाः सन्ति इत्यतः जातिभेदाः। तर्हि अस्यैव किञ्चित् निरूपणं। वृक्षः वर्धते।
वृक्ष इति प्रातिपदिकस्य कः अर्थः? यत्र वृक्षत्वं साधारणः धर्मः अस्ति तत्र वृक्षशब्दः प्रयुज्यते। सर्वेषु वृक्षेषु विद्यमानः साधारणः धर्मः वृक्षत्वम्। अतः सस्यं दृष्ट्वा एषः वृक्षः इति वयं न वदामः, सस्ये वृक्षपदं न प्रयुज्यते। अतः वृक्षशब्दस्य प्रयोगे निमित्तं किं? वृक्षत्वं। वृक्षत्वं, सस्यत्वं, शुनकत्वं, गोत्वं, गजत्वं इत्यादि जातिः इति पदेन व्यवह्रियते। वृक्षशब्दस्य प्रवृत्तिनिमित्तं जातिः, जातिम् उपलक्ष्य वृक्षशब्दस्य प्रयोगः। क्रियाम् उपलक्ष्य पाचकः इति पदस्य प्रयोगः। संज्ञाम् उपलक्ष्य चैत्र इति पदस्य प्रयोगः। एवमेव कुब्जः, कुब्जः क्रीडति। अत्र कुब्ज इति प्रातिपदिकस्य कः अर्थः? यस्य पृष्ठः, पृष्ठभागः अस्माकं शरीरे उन्नतः अस्ति सः कुब्जः इति उच्यते। यत्र कुब्जत्वम् अस्ति, किम् अहं कुब्जः? नैव, यतोहि मयि कुब्जत्वं नास्ति, कुब्जत्वं नास्ति, मम पृष्ठः उन्नतः नास्ति, अतः अहं कुब्जः न। यस्मिन् पुरुषे, यस्मिन् जने कुब्जत्वम् अस्ति, यत्र पृष्ठः उन्नतः अस्ति तत्र कुब्जपदस्य प्रयोगः। यत्र कुब्जत्वं वर्तते तत्र कुब्जशब्दः प्रयुज्यते। अतः कुब्जशब्दस्य प्रयोगे निमित्तम् अस्ति कुब्जत्वम्। अयं कश्चन गुणः। अतः कुब्जशब्दस्य प्रवृत्तिनिमित्तं गुणः। एवं क्रिया, क्षम्यताम्, एवं क्रिया, जातिः, गुणः, संज्ञा इत्येते शब्दस्य प्रवृत्तिनिमित्तानि। प्रवृत्तिनिमित्तं व्यक्तिश्च प्रातिपदिकार्थः। मन्दं मन्दं वयम् इदानीम् अंशत्रयं निरूपितं। क्रिया नाम किं, जातिः नाम का, गुणः नाम कः, संज्ञा नाम का इति चत्वारः अंशाः ज्ञाताः। एते चत्वारः अंशाः प्रवृत्तिनिमित्तानि। निमित्तं नाम कारणं, प्रवृत्ति नाम प्रयोग, प्रयोगकारणानि। कस्य प्रयोगकारणानि? प्रातिपदिकस्य प्रयोगस्य कारणानि। अस्तु, तर्हि अत्र व्यक्ति इति उक्तं। किमिदं व्यक्तिः इत्युक्ते, पुनः एतानि चत्वारि वाक्यानि अहं लिखितवान्। अत्र एकैकं पाचक इति प्रातिपदिकं। पाकक्रिया यस्मिन् अस्ति तां व्यक्तिं बोधयितुं पाचक इति प्रातिपदिकम्। एवमेव वृक्ष, एतत् प्रातिपदिकम्। एतत् प्रातिपदिकं जातिं, तादृश जातिविशिष्टां व्यक्तिं बोधयितुं वृक्ष इति प्रातिपदिकम्। अत्र मार्गे एकः पदार्थः अस्ति, किमपि वस्तु अस्ति, मनसि तद् वृक्ष इत्येव भवतु, तं दृष्ट्वा एषः वृक्षः इति वदामि। तदा मम मनसि किम् अस्ति? वृक्षत्वम् अस्ति वा, वृक्षः इति पदार्थः अस्ति वा? वृक्षः इति पदार्थः अस्ति। इदानीम् अहं रिसर्च् न करोमि किं वृक्षत्वं यत् सर्वेषु वृक्षेषु वर्तते इति। एकां व्यक्तिम् इत्युक्ते सिंगल ऑब्जेक्ट, एकां व्यक्तिं बोधयितुं वृक्ष इति प्रातिपदिकम्। चैत्र इति अस्ति। एतत् प्रातिपदिकं संज्ञां, तादृश संज्ञायुक्तां व्यक्तिं च बोधयति। अस्मिन् गणे यदि अहं चैत्रा इति वदामि तदा भवतां मनसि कस्य स्मरणं भवति? चैत्रा भगिन्याः स्मरणं भवति। सा एका व्यक्तिः। चैत्रा इति केवलं नाम। चैत्रा संज्ञायुक्ता व्यक्तिः का? चैत्रा भगिनी, या अस्माकं पाठे अधुना उपस्थिता। तदर्थं प्रातिपदिकस्य प्रयोगः। कुब्ज एतत् प्रातिपदिकं गुणं, तादृश गुणयुक्तां व्यक्तिं च बोधयति। अतः पाचक क्रियां बोधयति, क्रियायुक्तां व्यक्तिं बोधयति। वृक्ष जातिं बोधयति, जातियुक्तां व्यक्तिमपि बोधयति। चैत्र संज्ञां बोधयति, संज्ञायुक्तां व्यक्तिमपि बोधयति। सर्वत्र च च च च इति अस्ति। Is it
proper noun and common noun similarities? अहम् आङ्ग्लव्याकरणं न जानामि. I really am very poor in English. English I can speak, but I don't know English grammar. But Andre Mahodaya, Nan magu there can be ಹೇಳ್ಕೊಡ್ಬೇಕಾದ್ರೆ overlap also, right? There can be overlap of say guna, jati. Suppose somebody's name is Kubja, and suppose that person got the name Kubja because he is Kubja. Kubja ಬರ್ತಾ ಇದ್ದಾನೆ ರೋಡಲ್ಲಿ ನೋಡ್ರಪ್ಪ. But actually that may not be his name. No, he might have his name, but we all refer to him as Kubja. Or if you take the name Rama, okay, in Ramayana, Rama refers to Dasharathasya putraha. But suppose the same word Rama comes in some Upanishad, then there it is not referring to Ayodhyayayam Dasharathasya putraha Rama, but it is referring to a guna. Ramante asmin iti Ramaha. Those thinking of whom the yogis get great delight, that person is called Rama. Thinking of whom the yogis get great delight, that person is called Rama. Who is that person? Paramatma, Bhagavan, Ishvaraha. Ishvaraha nama, not Shivaha. I'm telling the Supreme. Without any nirguna, nirakara swarupa. There it is referring to Rama Tattvam, but not referring to a kaschana janaha yasya namadheyam, yasya sanya Rama astitina. So what will happen to words like uchchaihi, nichaihi and all? What will... They are also pratipadikarte eva. Uchchaihi, hai, nichaihi, lo. Tatra uchchatvam asti, jati. Uchchatvam Yatra uchchatvam asti, yatra nichatvam asti, tatra nichaihi, uchchaihi. Oh. So you will get sup purti uchchaihi nichaihi ge. See, what is the meaning of avyayam ityukte? Avyayam tatpadam bhavati yasya sarvasu vibhaktishu sarveshu vachaneshu cha samanam rupam. Tarhi cha iti avyayam. Tasya kani rupani cha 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 cha. तत्रापि सुप्रत्ययस्य योजनं भवति, किन्तु पुनः लोपः क्रियते. ಸೇಮ್ ಇರುತ್ತೆ. ಸುಪ್ರತ್ಯಯ ಬಂದ್ರೂನು ಅದದೇ ಇರುತ್ತೆ ಎಲ್ಲಾನು ಅಂತನಾ? ಯಾಕೆ ಅಂದ್ರೆ ಈಕ್ವೇಶನ್ ಹಿಂಗೆ ಚ ಪ್ಲಸ್ ಸುಪ್ರತ್ಯಯ ಪ್ಲಸ್ ತಸ್ಯ ಲೋಪಃ, ಚ ಪ್ಲಸ್ ಸುಪ್ರತ್ಯಯ ಪ್ಲಸ್ ತಸ್ಯ ಲೋಪಃ. ಸರ್ವೇಷು ವಚನೇಷು ಸರ್ವಾಸು ವಿಭಕ್ತಿಷು ಸರ್ವತ್ರ ಲೋಪಃ ಕ್ರಿಯತೆ. अतः पदं द्विविधम् एव, सुबन्तं तिङन्तम्. अव्ययम् इति तृतीयं प्रकारकं पदं नास्ति. ಹಾಗಾದ್ರೆ ಅವ್ಯಯಕ್ಕೆ ಏನಾಗುತ್ತೆ ಅಂದ್ರೆ ಸುಪ್ ಇರುತ್ತೆ, ಆದ್ರೆ ಅದು ಲೋಪ ಆಗುತ್ತೆ, ಅದರಿಂದ ಅದೇ ರೂಪನೇ ಎಲ್ಲಾ ಕಡೆನೂ ಇರುತ್ತೆ. अव्ययानि अपि सुबन्तानि एव, किन्तु तत्र सुप्रत्ययाः न दृश्यन्ते, ते लुप्ताः, तेषाम् अदर्शनं जातम्. इदानीं पुनः एकवारम् एतदेव सूत्रम् एकवारं पश्यामः. प्रातिपदिके अर्थे प्रथमा, अपि च लिङ्गमात्राधिक्ये परिणाममात्रे संख्यामात्रे. अहम् अन्यस्मात् अष्टाध्यायी पुस्तकात् अहम् एतद् एस्.सी. वासु इति आङ्ग्लभाषा व्याख्यानं स्वीकृतवान्. द सेन्स् आफ् प्रातिपदिका इस् टु डिनोट् मियर एक्सिस्टेन्स्. ಇವಾಗ ನಾನು ಸುಮ್ಮನೆ ಚೈತ್ರ ಮಂಗಳ ಅಂದ್ರೆ ಯಾರೋ ಒಬ್ರು ಇದ್ದಾರೆ, ಕರ್ತ ಅಂತ ನಾನು ಹೇಳ್ತಿಲ್ಲ. ಅವ್ರ ಕರ್ತಾನೂ ಆಗಿರ್ಬೋದು, ಕರ್ಮನೂ ಆಗಿರ್ಬೋದು. ಕರ್ಮ ಅಂದ್ರೆ somebody might be speaking to ಮಂಗಳ, so it can be ಕರ್ಮ ಪದಂ. ಚೈತ್ರ ಅಂತ ಯಾರೋ ಒಬ್ರು ಇದ್ದಾರೆ. ಸರಿ, ಪ್ರಾತಿಪದಿಕಾರ್ತೆ ಪ್ರಥಮ ಅಂದ್ರೆ ಟು ಡಿನೋಟ್ ಮಿಯರ್ ಎಕ್ಸಿಸ್ಟೆನ್ಸ್. ಅದು 4 ಟೈಪ್ಸ್ ಇರ್ಬೋದು: ಜಾತಿ, ಕ್ರಿಯಾ, ಗುಣ, ಸತ್ಯ ಅಂತ. So here we are not talking about making a sentence such. It is just to tell that so and so is there, just for existence purposes. So when I say the vakyam chaitrah tandulam pachati, when I say the vakyam chaitrah tandulam pachati, just by the word pachati I am saying karta is there. Okay,
But by pachati, I am not saying anything about karma, so I have to put dvitiya vibhakti for karma. So karta I have told, karma I have told, kriya I have told. But just to indicate what is the lingam of this karta, what is the name of this karta, how many such kartas are there, I will use pratipadika. But I am not telling, prathama vibhakti is not denoting its kartrutvam. Prathama vibhakti is denoting its lingam, its sankhya vachakatvam. Those things it is denoting. Or it is denoting that sanya, name of that karta, how many kartas are there, and which lingam is that karta. Those things I am going to achieve by pratipadikam, by prathama vibhakti. Kartrutvam is told in pachati, tatraiva asti. But in chaitrena tandulaha pachyate, since pachyate is not talking about karta, I have to use a vibhakti to indicate karta. Kartrukaranayoho tritiya, ataha chaitrena tandulaha pachyate. This example, what they have given, Chaitraha Tandulam Pachati, is not relevant to Tritiya, is it? They have not given that example for Tritiya. They have given that example for defining karta, swatantraha karta. Swatantraha Karta. Oh, the intention here, that example is also there. I wanted to achieve two things in one stroke. So I changed the example. But again, I came back to that. I'll come back to that same. But we have discussed both now. Chaitraha tandulam pachati, chaitrena tandulaha pachyate. Both we have discussed. See, the start point is kriyapadam. Then the next step is abhihitam va, na abhihitam va. If it is abhihitam, then if karta is abhihitam, then we will put prathama vibhakti. Prathama vibhakti. If karta is anabhihitam, then we have to use tritiya vibhakti. Everything starts from kriya padam. Tatra kim abhihitam, kim na abhihitam. If it is already said, why can't we tell again? So what is there if we tell 2 times? Remember that example. Balaha jalam udakam pibati. द्वितीय पदस्य प्रयोजनं नास्ति. किमर्थं द्विवारं वक्तव्यं? यदि एकेन एव पदेन अर्थसिद्धिः भवति. This we have to keep pondering over this. The विषयः तथैव अस्ति. अग्रे गच्छामः. संबोधने च इति एकं सूत्रम् अस्ति. अत्र च इति पदम् अस्ति. अर्थात् पूर्वं अस्मात् सूत्रात् पूर्वं किम् अस्ति? प्रातिपदिकार्थलिंग परिमाण वचन मात्रे प्रथमा संबोधने च इत्युक्ते संबोधने अपि प्रथमा विभक्तिः अस्ति. अरे, you could have added this word sambodhana in the previous statement and given us one single sutram, no? Pratipadikaarthalinga parimana vachana sambodhana matre prathama. Correct. No, why did you write one more sutram just for sambodhana? Is ekah prashnah. उत्तमः प्रश्नः किल. किमर्थम् अत्रापि तदेव उच्यते संबोधने प्रथमा स्यात् इति. अत्र किम् उत्तरम् इत्युक्ते अत्र ग्रन्थे लिखितं तद्वदामि. उदाहरणं हे राम पाहि मां पाहि. अत्र दशरथस्य ज्येष्ठः पुत्रः इति प्रातिपदिकार्थस्य अपेक्षया अधिकः अर्थः गम्यते. केवलं नामकथनं नास्ति. What is the difference between Ramaha and Rama? Rama, it means Sambodhana Rupa. What is the difference between Ramaha and He Rama? The intention is not to tell that Dasharathasya Putraha. The intention is to call him and talk to him or something like that. Yes, excellent. Grabs his attention. That only is called abhimukhya-karanam sambodhanam. Sambodhanam iti padasya kaha arthaha? Abhimukhya-karanam. Saha mama abhimukhi bhavatu. Mata pakashalayam pakakaryam karoti. Aham prakoshte upavishami. He Manoja iti mata mam ahvayati. Tena mata kim ichchati? Mam društva kimapi vaktum ichchati mata. Aham matuhu आभिमुखी गच्छेत्. मातुः आभिमुख्यं गच्छेत्. अहं
मातुः आभिमुख्यं गच्छेयं, क्षम्यताम्, उत्तमपुरुषः प्रयोगः, अहं मातुः आभिमुख्यं गच्छेयम् इत्युक्ते ತಾಯಿ ಮುಂದೆ ಹೋಗಿ ನಿಂತ್ಕೊಂಡು ಮಾತಾಡ್ಸ್ಬೇಕಂತ ತಾಯಿ ಕರಿತಾ ಇದ್ದಾರೆ. ಸೊ ಹೇ ರಾಮ is more than just a ಪ್ರಾತಿಪದಿಕಾರ್ಥಃ. ಪ್ರಾತಿಪದಿಕಾರ್ಥಃ tells of only mere existence. राम इति संज्ञायुक्ता काचित् व्यक्ति अस्ति रामः. हे राम इत्यत्र कश्चन अधिकः अर्थः अत्र कश्चन अधिकः अर्थः अपि अत्र योजितः अस्ति. कः सः अधिकः अर्थः इत्युक्ते संबुद्धि अर्थः. संबुद्धि अर्थः नाम संबोधनार्थः. संबोधनः अर्थः नाम आभिमुख्यकरणं. सः मम पुरतः आगत्य मया सह संवादं कुर्यात् इति आभिमुख्यकरणम्. अवगतं वा? अयम् अर्थे प्रातिपदिके इत्यत्र नास्ति. संबोधन अर्थस्य यः अंशः अधिकः अंशः अस्ति सः प्रातिपदिके न तिष्ठति. अतः पृथक् सूत्रेण उच्यते यत् संबोधने अपि प्रथमा विभक्तिः इति. तदेव अस्माकं ग्रन्थे अपि लिखितम्. अनेन रामशब्दात् प्रथमा विभक्तिः भवति. दशरथस्य ज्येष्ठः पुत्रः इति केवलं तत्र कथनमात्रमस्ति. कश्चन जनः तादृशः अस्ति इति प्रातिपदिकस्य अर्थः. किन्तु तस्य अर्थस्य अपेक्षया अधिकः कश्चन विशिष्टः अर्थः अस्ति संबुद्धिः अर्थः, संबुद्ध्यर्थः. संबोधनं नाम संबुद्धिः, संबोधनं संबुद्धिः इति पर्यायपदानि. अतः अत्र पृथक् सूत्रेण अत्र प्रतिपादितम्. अस्मिन् सन्दर्भे अपि प्रथमा विभक्तिः एव विधीयते. तत्र प्रक्रियायां कश्चन सूक्ष्मभेदः. रामः, रामौ, रामाः, किन्तु संबोधने हे राम, हे रामौ, हे रामाः. केवलम् एकवचने प्रत्ययस्य लोपः भवति. प्रत्ययः स्थाप्यते, पुनः प्रत्ययः निष्कास्यते. प्रत्ययः विहितः भवति, तस्य प्रत्ययस्य लोपः भवति. अतः केवलम् एकवचन रूपे एव सर्वेषु संबोधन विभक्ति रूपेषु व्यत्यासः दृश्यते. केवलम् एकवचन रूपे. द्विवचने बहुवचने च यथा प्रथमा विभक्त्यां तथैव संबोधन विभक्त्यामपि. अतः तत्र संबोधना विभक्ति इत्येव नास्ति, तत्र प्रथमा विभक्तिः एव. संबोधना विभक्तिः इति दुष्टप्रयोगः. तादृशी विभक्तिः एव नास्ति. प्रथमा विभक्तिः एव संबोधनार्थे इति वक्तव्यम्. अस्तु, विरामः. किञ्चित् जलं पिबामि. स्वल्प कन्फ्यूषन्, स्वल्प क्लारिटी, मिश्रभावः. महोदय, इदानीं यदि संबोधना आगच्छति तदा हे इति, हे भो वा ऐ इति आगन्तव्यमेव. केवलं राम कृष्ण इति नास्ति एव. इदानीं साहित्ये मैनुस्क्रिप्ट्स् मध्ये पूर्वं यदा ग्रन्थाः प्रकाशिताः भवन्ति स्म तेषु संबोधनार्थं पृथक्तया हे भो इति रूपाणि न दृश्यन्ते. अयं कश्चन आधुनिकः उपायः अस्माभिः आश्रितः. यतोहि वयं सर्वे बालाः. तत्र अस्माकं ज्येष्ठाः संस्कृतभारत्यां ज्येष्ठाः एतादृशान् बहून् उपायान् चिन्तितवन्तः. तद्यथा पञ्चलकाराणाम् एव आदौ बोधनं भवतु, संबोधनार्थे हे इति पदं योजयामः. एतादृशान् मध्यमपुरुषस्य अध्यापनं प्रथमस्तरे एव मा भवतु. त्वं पदस्य अपेक्षया भवान् पदस्य प्रयोगम् अधिकतया कुर्मः इति केचन उपायाः अस्माकं ज्येष्ठैः चिन्तिताः. तथा हे इति प्रयोगः अद्यत्वे अधिकतया दृश्यते. पूर्वमपि प्रायः स्यात्, किन्तु न यथा अद्यत्वे नियमेन अस्ति, न तथा पूर्वम्. अस्माकं सरल अवगमनं भवतु इति धिया एतादृशः उपायः
ಈಗ ನಿಮ್ಗೆ ಎಷ್ಟು ಪೇಜ್ ಇದೆ ಅಂತ ನಾನು ತೋರಿಸ್ತೀನಿ, ನೀವ್ ಹೇಳಿ. ಪೇಜ್ ನಂಬರ್ 8 ಅಲ್ಲಿ ಇದೀವಿ. 8 to 9 ಮಾಡಿದ್ರೆ ಇದು ತೃತೀಯ ವಿಭಕ್ತಿ ಆಗೋಗುತ್ತೆ. ಮಾಡೋಣವಾ? ನಮಸ್ತೆ ಮಹೋದಯ. ನಮಸ್ಕಾರ. ನಮಸ್ಕಾರ. ಮಹೋದಯ ಇದು ಮೇನ್ ಕೋರ್ಸ್ ಕಷ್ಟ ಇತ್ತು, ಈಗ ಡೆಸರ್ಟ್ ಬಂದಿದೀವಿ. ನೀವು ಡೆಸರ್ಟ್ ಬಂದಿದ್ದೀರಾ. ಡೈಜೆಸ್ಟೇ ಆಗಿಲ್ಲ ಮಹೋದಯ ಇನ್ನ. ಮೇನ್ ಕೋರ್ಸ್ ಡೈಜೆಸ್ಟ್ ಆಗಿಲ್ಲ ಅಂತ ಹೇಳಿದ್ರು. ನಮ್ದು ಸಿಹಿ ಕಹಿ ಚಂದ್ರು ಗೊತ್ತಲ್ವಾ, ಬೊಂಬಾಟ್ ಭೋಜನ ಅಂತ ಕಾರ್ಯಕ್ರಮ ಬರ್ತಾ ಇತ್ತು. ಅವ್ರು ಹೇಳ್ತಾರೆ ಸಿಹಿ ಕಹಿ ಚಂದ್ರು. ಸುಮಾರು ಹೋಟ್ಲಲ್ಲಿ ಅವ್ರದ್ದೊಂದು ಫೋಟೋ ಇರುತ್ತೆ, ದಿಸ್ ಹೋಟ್ಲ್ ಇಸ್ ಸರ್ಟಿಫೈಡ್ ಬೈ ಬೊಂಬಾಟ್ ಭೋಜನಂ, ಕ್ವಾಲಿಟಿ ಇದೆ ಅಂತ ಏನೋ ಒಂದು ಪೋಸ್ಟರ್ ಹಾಕೊಂಡಿರ್ತಾರೆ. ಅವನ ಹೆಸರೇ ಸಿಹಿ ಕಹಿ ಚಂದ್ರು ಅಂತ. ಅವ್ರು ಹೇಳ್ತಾರೆ, ಇವಾಗ ಬಿಸಿ ಬಿಸಿ ತುಂಬಾ ಎಣ್ಣೆ ತುಪ್ಪ ಹಾಕಿರೋ ಮಸಾಲೆ ದೋಸೆ ತಿಂತೀವಿ, ನಮ್ ನಾಲ್ಗೆಗೆ ಅದು ರುಚಿ. ಬಟ್ ಅದನ್ನ ಜೀರ್ಣ ಮಾಡ್ಕೊಡಕ್ ನಮ್ಗೆ ಶಕ್ತಿ ಇಲ್ಲ ಅಂದ್ರೆ ಅದಾದ್ಮೇಲೆ ಬಿಸಿ ಬಿಸಿ ಕಾಫಿ ಕುಡಿಬೇಕಂತೆ. ಬಿಸಿ ಬಿಸಿ ಕಾಫಿ ಕುಡಿದ್ರೆ ಆ ಮಸಾಲೆ ದೋಸೆ ಎಲ್ಲ ಜೀರ್ಣ ಆಗ್ಬಿಡುತ್ತಂತೆ. ಅದೇ ರೀತಿ ಈಗ ಮೇನ್ ಕೋರ್ಸ್ ಚೈತ್ರಾ ಭಗಿನಿ ಹೇಳ್ತಿದ್ರು ಡೈಜೆಸ್ಟ್ ಆಗಿಲ್ಲ. ಈಗ ಡೆಸರ್ಟ್ ಸಾಧಕ ತಮಂ ಕರಣಂ ಅಂತ ಓದ್ಬಿಟ್ರೆ ಮೇನ್ ಕೋರ್ಸ್ ಡೈಜೆಸ್ಟ್ ಆಗ್ಬಿಡುತ್ತೆ ಅಂತ. ಸೊ ನಾನು ಆ ಟೈಮಿಗೆ ಕರೆಕ್ಟ್ ಆಗಿ ಬಂದಿದ್ದೀನಿ. ಹೌದೌದು, ಕಾಫಿ ಟೈಮ್ ಬಂದಿದ್ದೀರಾ. ಓಕೆ, ವಿಲ್ ಕಂಟಿನ್ಯೂ. ಸಾಧಕತಮಂ ಕರಣಂ इति करणसूत्रस्य विषये एतत् सूत्रं वर्तते. अत्र ग्रन्थे किं लिखितं? क्रियासिद्धौ प्रकृष्ट उपकारकं कारकं करणसंज्ञं स्यात्. किमेतत्? यद् व्यापार अव्यवधानेन व्यापाराव्यवधानेन इति तत्र समस्तं पदं लिखितं ग्रन्थे. अत्र अहं विभजनं कृतवान्. व्यापार अव्यवधानेन, अव्यवधानेन नाम वितौट ब्रेक, कंटिन्यूअसली, until what time? Until क्रियाफल निष्पत्तिः. That साधकम which is used continuously until that kriyas phalam is achieved, क्रियाफल निष्पत्ति पर्यन्तं यद् साधकम प्रयुज्यते तत् साधकम करणं भवति. तदेव साधकतमं करणं भवति. इदानीं मन्दं मन्दं पठामः. क्रियासिद्धौ अनेकानि साधकानि भवन्ति. तेषु साधकेषु यत् प्रकृष्टम् अस्ति तत् साधकतमम् इति उच्यते. इदानीम् एकम् उदाहरणं. कश्चन व्याधः न अस्तु, कश्चन अस्ति, किं वनवासी अस्ति. सः परशुः नाम एक्स्, परशुना वृक्षं चिनत्ति. अत्र विसर्गः दोषः. परशुना वृक्षं चिनत्ति. अत्र परशुना इति पदं किमस्ति? तृतीया विभक्त्याम् अस्ति. किमर्थं? करणं. कीदृशं करणं? साधकतमं करणं. तत् कथं साधकतमं करणम् इति? तत्र वृक्षच्छेदनार्थं रज्जु रोप आवश्यकं. प्रायः ಲ್ಯಾಡರ್ಗೆ ಏನ್ ಹೇಳ್ತೀವಿ ಸಂಸ್ಕೃತದಲ್ಲಿ? ಶ್ರೇಣಿನ. ಸೋಪಾನನ್ ಸ್ಟೆಪ್ಸ್ ಆಗ್ಬಿಡುತ್ತೆ. ಅಸ್ತು ಲ್ಯಾಡರ್ ಪದಂನ ಸ್ಮರಾಮಿ. ಡಿಕ್ಷನರಿ ನೋಡಿ ಒಂದ್ಸಲ. ಲ್ಯಾಡರ್ ಕಿಂ ತತ್ ಪದಂ? ಲ್ಯಾಡರ್ ಏಣಿನ ಕನ್ನಡ ನಿಶ್ರೇಣಿ. ಕರೆಕ್ಟ್, ನಿಶ್ರೇಣಿ. ನಿಶ್ರೇಣಿ ಇತಿ ಲ್ಯಾಡರ್. ನಿಶ್ರೇಣಿ, ಅದರಿಂದಲೇ ಏಣಿ ಅಂತ ಬಂದಿದೆ ಕನ್ನಡದಲ್ಲಿ. ಹೌದು, ಕರೆಕ್ಟ್. ಏಣಿ ನಾವೆಲ್ಲ ಶಾರ್ಟ್ ಮಾಡ್ಕೊಂಡ್ಬಿಡ್ತೀವಿ. ನಿಶ್ರೇಣಿ. ನಿಶ್ರೇಣಿ आवश्यकी, रोप आवश्यकं, पुनश्च शरीरे बलम् आवश्यकं, पुनः किञ्चित् स्थलम् आवश्यकं. यतोहि यदा वृक्षः अधः पतति, यदि तत्र केचन जनाः तिष्ठन्ति चेत् तेषाम् अनपेक्षितं मरणं भवति. अतः स्थानस्य अवकाशः अपि आवश्यकः. एतानि सर्वाणि साधकानि. किं कार्यं साधयितुं? वृक्षच्छेदकार्यं साधयितुं. तथापि अहं केवलं परशुना चिनत्ति इति वदामि. इतोपि अपरम् उदाहरणम्. अग्निना पचति. अहो, सत्यं
पात्रम् अस्ति, तण्डुलाः सन्ति, जलम् अस्ति, पाचकः अस्ति, किन्तु अग्निः नास्ति चेत् तर्हि पाकक्रिया कथं न भवति एव। अतः अत्र अग्निना पचति, अग्निः एव साधकतमं करणम् अस्ति। सर्वेषु साधकेषु साधकतमं तमप्रत्ययः, अतः अत्र तृतीया विभक्तिः। अयं प्रश्नः उत्तमः, साधकतमस्य निर्णयः कथं क्रियते इति। समाधानमस्ति, यस्य साधनस्य प्रयोगात् अनन्तरम् एव इदानीम् एषा क्रिया समाप्ता जाता इति वक्तुं शक्यते, तस्य साधकस्य अथवा साधनस्य साधकतमरूपेण ग्रहणं भवति। ततः तस्य करणसंज्ञा, ततः तस्य तृतीया विभक्तिः। 3 स्टेप्स् साधकानि सन्ति, तेषु साधकेषु किं साधकतमं प्रकृष्टं मोस्ट इंपॉर्टेंट, द्वितीयं तस्य करणसंज्ञा, तृतीयं तृतीया विभक्तिः इति तत्र क्रमत्रयम्। अपरम् उदाहरणं, यथा वृक्षच्छेदन क्रियायां यावत् परशुना वृक्षे प्रहारः क्रियते तावत् पर्यन्तम् एव छेदन कार्यं प्रचलति। परशोः प्रयोगः समाप्यते चेत् छेदन कार्यमपि समाप्तं मन्यते, अतः परशुना चिनत्ति। यावत् कालं तस्य साधकस्य प्रयोगः क्रियते तावत् पर्यन्तं क्रियायाः फलस्य निष्पत्तिः समाप्तिं न गच्छति, तर्हि तस्य पदार्थस्य साधकतमम् इति उच्यते इति सामान्य व्यवहारः। अतः छेदन कार्ये परशोः गुरुः परशोः साधकतमरूपेण ग्रहणं कृत्वा तस्य करणसंज्ञा क्रियते, येन परशुना चिनत्ति इति प्रयोगः सिद्ध्यति। एवमेव पचनकार्ये विद्यमानेषु बहुषु साधनेषु अग्नेः प्रयोगात् अनन्तरं पचनक्रिया समाप्यते। ತಾಯಿ ಹೇಳ್ತಾರೆ, ಹೋಗಿ ಸ್ಟವ್ ನೋಡ್ಕೊಂಡು ಆಫ್ ಮಾಡಪ್ಪ ಅಂತ. ಆಫ್ ಮಾಡಿದ್ರೆ ಆಯ್ತು, ಅನ್ನ ಅದು ಕುಕಿಂಗ್ ಆಗಿದೆ ಅಂತ ಅರ್ಥ. ಅಲ್ಲಿವರೆಗೂ ಅದು ಇಟ್ ಹ್ಯಾಸ್ ಟು ಬಿ, ದ ಸ್ಟವ್ ಹ್ಯಾಸ್ ಟು ಬಿ ಬರ್ನಿಂಗ್. ಪಚನ ಕ್ರಿಯಾ ಸಮಾಪ್ಯ ಅಂದ್ರೆ ಅಗ್ನಿ ಎಲ್ಲಿ ತನಕ ಇದೆಯೋ ಅಲ್ಲಿ ತನಕ ಪಚನ ಕಾರ್ಯ ಆಗುತ್ತೆ. ಯಾವಾಗ ಪಚನ ಸಿದ್ಧಿ ಆಗಿದೆಯೋ ಅವಾಗ ಒಂದ್ ನಿಮಿಷ, ಅಗ್ನಿ so long as fire is there on, okay, another way to tell it. Now what is the goal of pachana kriya? Viklittihi mrudutvam. Agree? Yes. That mrudutvam will happen only in the presence of agni. You have vessel, water, grains, but without agni that mrudutvam will not be achieved. You might argue very differently and say, okay, I will keep agni, vessel and tandula, I will not put water, will mrudutvam come? That argument also is correct only. Okay, but vivak, that's why one vakyam is there, friend. Sadhakatamam vivakshadhinam. ಇವಾಗ ಸಾಮಾನ್ಯವಾಗಿ ಮನೆಯಲ್ಲಿ ನೀರ್ ಆಗೋಗಲ್ಲ, ಅಕ್ಕಿ ಆಗೋಗಲ್ಲ, ಗ್ಯಾಸ್ ಆಗೋಗುತ್ತೆ. ಸಿಲಿಂಡರ್ ಚೇಂಜ್ ಮಾಡ್ಬೇಕು, ಗ್ಯಾಸ್ ಆಗೋಗಿದ್ರೆ ಎಲ್ಲ ಇದ್ದನ್ನು ಏನ್ ಮಾಡಕ್ ಆಗಲ್ಲ. ಸೊ ಅದೊಂದು ಕ್ರಿಟಿಕಲ್ ಎಲಿಮೆಂಟ್, ಅದೊಂದು ಅದ್ರ ಸಪ್ಲೈ 24 hours ಫ್ರೀ ಆಗಿರಲ್ಲ. ಸೊ ಅದಕ್ಕೆ ಅದ್ರಲ್ಲಿ ವಿವಕ್ಷ ನಮ್ದು ಜಾಸ್ತಿ. ಅದೇ ಮೇನಪ್ಪ, ಸ್ಟವ್ ಇಲ್ದೇ ಇದ್ರೆ ಹೆಂಗಪ್ಪ ಅಡ್ಗೆ ಮಾಡೋದು ಅಂತ. ಆಯ್ತು, ಸ್ಟವ್ ಇದೆ, ನೀರಿಲ್ಲ ಅಂದ್ರೆ ಅಡ್ಗೆ ಮಾಡಕ್ ಆಗುತ್ತಾ? If it comes to that situation where throughout gas is available but water is not available and water is severe shortage, that time we can say aham jalena paka karyam karomi. Then that time we don't have to say aham agnina karomi. ಮಹೋದಯ, whatever is the most critical anta. ಮಹೋದಯ, ಇದೆಲ್ಲ ಇದ್ರೂನು ಮಾಡೋರ್ ಬೇಕಲ್ಲ. ಕರ್ತಾಗೆ ಅದಕ್ಕೋಸ್ಕರ ಅದೇ ಅದಕ್ಕೋಸ್ಕರ ಒಂದು ಪ್ರಶ್ನೆ ನೀವು ಕೇಳ್ಬೋದು, ಅದೇನು ಒಂದೇ ವಿಭಕ್ತಿಯಲ್ಲಿ ಎರಡು ಕಾರಕ ಯೋಜಿಸಿದ್ದಾರೆ ಅಂದ್ರೆ ಕರ್ತೃಕರಣಯೋಹ ತೃತೀಯ ಅಂತ ಹೇಳಿದ್ದಾರೆ ನಮ್ ಪಾಣಿನಿ. ಕರ್ತೃಕರಣಯೋಹ ತೃತೀಯ, ಕರ್ತಾಗೂನು ಪ್ರಾಧಾನ್ಯ ಇದೆ ಅಂತ ತೋರ್ಸ್ಲಿಕ್ಕೆ ಆತರ ಒಂದೇ ಸೂತ್ರದಲ್ಲಿ 2 ಕಾರಕ ಹೇಳ್ಬಿಟ್ಟು ಒಂದೇ ವಿಭಕ್ತಿ ಕೊಟ್ಟಿದ್ದಾರೆ.
ಚೈತ್ರಾನು ಇರಬೇಕು ಅಂತ ಹೇಳಕ್ಕೆ. ಅಗ್ನೇಃ ಪ್ರಯೋಗಾತ್ ಅನಂತರಂ ಪಚನ ಕ್ರಿಯಾ ಸಮಾಪ್ಯತೆ ಇತಿ ಸ್ವೀಕೃತ್ಯ ಅಗ್ನೇಃ ಸಾಧಕತಮ ರೂಪೇಣ ಗ್ರಹಣಂ ಕೃತ್ವಾ ತಸ್ಯ ಕರಣ ಸಂಜ್ಞಾ ಸಂಭವತಿ येन अग्निना पचति इति प्रयोगः सिद्ध्यति. किन्तु अत्र एकम् अस्माभिः चिन्तनीयं, साधकतमं विवक्षाधीनम् ಅಂತ. कश्चन वदति परशुना वृक्षं चिनत्ति, अन्यः वदति बलेन वृक्षं चिनत्ति इति. ನೀವೇ ಹೇಳಿ, ಈ ಎರಡು ವಾಕ್ಯದ್ದು ವಿವಕ್ಷಾ ಭೇದಃ ಕಹ ಅಂತ. ಎರಡೂ ಕರೆಕ್ಟ್ ಏನಾ? ಹೌದು. ಬಟ್ ಇಲ್ಲಿ ವಿವಕ್ಷಾ ಭೇದಃ ಕಹ? ಅದು ಒಂದು ಯಾವ್ದ್ರಿಂದ ಸಾಧಿಸಿದ್ವಿ ಅಂತ ಹೇಳ್ತಾ ಇದೆ, ಇನ್ನೊಂದು ಪರಿಶ್ರಮ ಹೇಳ್ತಾ ಇದೆ. ಇವಾಗ ನಾನೊಂದು ಎಕ್ಸಾಂಪಲ್ ಕೊಡ್ತೀನಿ. ಇಬ್ಬರಿದ್ದಾರೆ, ಇಬ್ಬರ ಕೈಯಲ್ಲಿನೂ ಒಂದೇ ಮಾಡೆಲ್, ಈಕ್ವಲ್ ಶಾರ್ಪ್ನೆಸ್, ಒಂದೇ ಹೈಟು, ಒಂದೇ ವೆಯ್ಟು, ಒಂದೇ ಮ್ಯಾನುಫ್ಯಾಕ್ಚರಿಂಗ್ ಡೇಟು, ಎರಡು ಪರಶು ಇದೆ. ಒಬ್ಬನು ಟ್ರೀನ ಕಟ್ ಮಾಡ್ಲಿಕ್ಕೆ ಒಬ್ಬನ್ಗೆ ಆಗ್ಲಿಲ್ಲ, ಇನ್ನೊಬ್ಬನ್ಗೆ ಆಯ್ತು. ಆವಾಗ ಇನ್ನೊಬ್ನು ಹೆಂಗಪ್ಪ ನೀನು ಟ್ರೀನ ಕಟ್ ಮಾಡ್ದೆ ಅಂದ್ರೆ, ಅಹಂ ಸಹ ಬಲೇನ ಚಿನ್ನತ್ತಿ. ಅಲ್ವಾ? ಇಬ್ಬರ ಕೈಯಲ್ಲೂ ಅದೇ ಆಕ್ಸ್ ಇತ್ತು, ಬಟ್ ಒಬ್ಬನಿಗೆ ಟೆಕ್ನಿಕ್, ಒಬ್ಬನಿಗೆ ಸ್ಟ್ರೆಂತ್ ಇತ್ತು ಕೈಯಲ್ಲಿ. ಬಾಹುಬಲಂ ಆಸೀತ್ ಅತಃ ಸಹ ಬಲೇನ ವೃಕ್ಷಂ ಚಿನ್ನತ್ತಿ. ಅವನು ಪರಶು ಪ್ರಯೋಗ ಮಾಡಿದಾನೆ, ಇನ್ನೊಬ್ನು ಮಾಡಿದಾನೆ, ಬಟ್ ಇನ್ನೊಬ್ಬನ್ಗೆ ಆಗ್ಲಿಲ್ಲ ಕೆಲ್ಸ, ಇವನ್ಗೆ ಆಯ್ತು ಕೆಲ್ಸ. ಇನ್ನೊಂದು ವಾಕ್ಯ ಹೇಳ್ಬೋದು. ನೀವೇ ಹೇಳಿ ಇಲ್ಲೇನ್ ಇರ್ಬೋದು ಅಂತ. ಹಲೋ ಮಹೋದಯ, ಅವಾಗ ಪರಶುನ ಬಲೇನ ಚಿನ್ನತ್ತಿ ಆಗಲ್ವಾ? ಬಂದೆ, ಅದಕ್ಕೂ ಬಂದೆ. ಅದ್ರ ಮುಂಚೆ ಇನ್ನೊಂದು ವಾಕ್ಯ ಹೇಳೋಣ. ಚಾತುರ್ಯೇಣ ಚಿನ್ನತ್ತಿ ಅಂತ. 3 ಜನ ಇದ್ರು, 3 ಜನಕ್ಕೂ ಸೇಮ್ ಮಾಡೆಲ್, ಸೇಮ್ ಮ್ಯಾನುಫ್ಯಾಕ್ಚರಿಂಗ್ ಡೇಟ್, ಮೇಡ್ ಇನ್ ಇಂಡಿಯಾ ಆಕ್ಸ್, 3ದು ಒಂದೇ ಸ್ಟ್ರೆಂತ್. ಬೈಸೆಪ್ಸ್ ಮೆಷರ್ ಮಾಡಿದ್ರೆ 3 ಜನಕ್ಕೂ 25 ಇಂಚಸ್ ಇದೆ. ಆದ್ರೆ ಒಬ್ಬನೇ ವೃಕ್ಷಚ್ಛೇದ ಕಾರ್ಯ ಮಾಡಿದ್ದಾನೆ. ಸಹ ಕಥಂ ಸಾಧಿತವಾನ್? ಸಹ ಚಾತುರ್ಯೇಣ ಚಿನ್ನತ್ತಿ. ಹೆಂಗಂದ್ರೆ, ಇವಾಗ ಬಲ ಇದ್ದು ಆಕ್ಸ್ ಇದ್ರು ಸಾಕಾಗಲ್ಲ, ಎಲ್ಲಿ ಹೊಡಿಬೇಕಂತ ಬುದ್ಧಿ ಇರ್ಬೇಕಲ್ವಾ. ಟ್ರೀಯಲ್ಲಿ ಯಾವ ಆಂಗಲ್ ಅಲ್ಲಿ ಹೊಡಿಬೇಕು, ಯಾವ ಸ್ಪಾಟ್ ಅಲ್ಲಿ ಹೊಡಿಬೇಕು, ಯಾವ ಟೆಕ್ನಿಕಲ್ ಹೊಡಿಬೇಕು, ಎಷ್ಟು ಎಳ್ಕೋಬೇಕು. ಚಾತುರ್ಯೇಣ ಚಿನ್ನತ್ತಿ. ಆಯ್ತಪ್ಪ, ಇವಾಗ ಅಥ್ಲೆಟಿಕ್ ಕಾಂಪಿಟೇಷನ್ ಇಲ್ಲಿ ಇನ್ನೊಬ್ಬನಿಗೆ ಔಟ್ಸೋರ್ಸ್ ಮಾಡಿ ಅವನ ಕೈಲಿ ಕೆಲಸ ಮಾಡಿಸಿದ್ರೆ, ತತ್ರಾಪಿ अपरं सूत्रम् अस्ति, तदर्थमेव निच् प्रत्ययस्य प्रयोगः क्रियते. इत्युक्ते रामः भरतेन रावणः मारितः, और रामः लक्ष्मणेन इन्द्रजित् हतः. ಔಟ್ಸೋರ್ಸಿಂಗ್ ಇದು, ಔಟ್ಸೋರ್ಸಿಂಗ್ ಅದು. ಅದೇ ನಿಚ್ ಪ್ರತ್ಯಯ. ಮಾರಿತಃ ಪಿತಾ ಪುತ್ರಂ ವಾಹನೇನ ವಿದ್ಯಾಲಯಂ ಗಮಯತಿ. ಸಾಕ್ಷಾತ್ ತಂದೆ ಹೋಗಿ ಡ್ರಾಪ್ ಮಾಡಲ್ಲ, ಬಸ್ ಅರೇಂಜ್ಮೆಂಟ್ ಮಾಡಿಸಿದರೆ ಬಸ್ಸಲ್ಲಿ ಕಳಿಸ್ತಾ ಇದ್ದಾರೆ ಹುಡುಗನ್ನ. ತತ್ರಾಪಿ ಭವತಿ अस्माकं सद्यः अस्माकं पाठ्यक्रमे तत् सूत्रं नास्ति, किन्तु तत्रापि तदर्थमपि एकं सूत्रम् अस्ति. तत् कर्तृकरण किं स्वतन्त्रः कर्ता इति एकं सूत्रं पठितं किल. स्वतन्त्रः कर्ता, स्वतन्त्रः कर्ता इति एतत् सूत्रं भवन्तः मम अष्टाध्यायी द्रष्टुं शक्नुवन्ति वा? अष्टाध्यायी पेज ನೋಡಕ್ ಆಗ್ತಾ ಇದೆಯಾ ನಿಮಗೆ? ಇಲ್ಲ, ನಮಗೆ ನಮ್ಮ ಟೆಕ್ಸ್ಟ್ ಬುಕ್ ಇಟ್ಕೊಂಡಿದೀವಲ್ಲ. ಇಲ್ಲ, ನಿಮ್ದ್ರಲ್ಲಿ ಕಾಣಿಸ್ತಾ ಇದೆ. ಇನ್ನೊಂದ್ಸಲಿ ಶೇರ್ ಮಾಡ್ತೀನಿ ಎಂಟೈರ್ ಸ್ಕ್ರೀನ್. ಐ ವಾಂಟೆಡ್ ಟು ಶೋ. ಸೊ ಇಲ್ಲಿ ಅಷ್ಟಾಧ್ಯಾಯಿ ಸ್ವತಂತ್ರ ಕರ್ತ ಅಂತ ಇದೆ ಅಲ್ವಾ, ಇದು ಸೂತ್ರ ಕಾಣಿಸ್ತಾ ಇದೆಯಾ? ಕಾಣಿಸ್ತಿದೆ ಮಹೋದಯ. ಅಗ್ರಿಮಂ ಸೂತ್ರಂ ಪಶ್ಯಾಮಃ. ಇದಾನಿಂ ಅಗ್ರಿಮಂ ಸೂತ್ರಂ ಪಶ್ಯಾಮಃ. ತತ್ ಪ್ರಯೋಜಕಃ ಹೇತುಶ್ಚ ಅಂದ್ರೆ ಔಟ್ಸೋರ್ಸಿಂಗ್. ಈ ನೆಕ್ಸ್ಟ್ ಸೂತ್ರನೇ ಕರ್ತ. ಯು ಕ್ಯಾನ್ ಆಲ್ಸೋ ಬಿ ಅ ಕರ್ತ ವಿತೌಟ್ ಡೂಯಿಂಗ್ ದಿ ಆಕ್ಷನ್, ಬಟ್ ಯು ವಿಲ್ ಮೇಕ್ ಸಂಬಡಿ ಡೂ ದಿ ಆಕ್ಷನ್ ಆಲ್ಸೋ. ಯು ವಿಲ್ ಬಿ ಕಾಲ್ಡ್ ಕರ್ತ ಓನ್ಲಿ, ಬಟ್ you are a different karta. That time you will be called prayojakah karta.
you will not do the act directly, but you will make somebody do the act. Pita devadattam gamayati. Devadattah sakshat na gacchati. Pita devadattam gamayati. So father will make Devadatta go. So in that sense also there is kartrutvam, but it is not direct kartrutvam. Prayojakatvam asti atra. This is where nich pratyayasya prayogah. Gamayati, pathayati, lekhayati, khadati, khadayati, खादयति बोधयति bodhati, bodhayati, ददाति, दापयति. अत्र अस्य सूत्रस्य प्रसक्तिः वर्तते. इदानीम् एतं विषयं त्यजामः, पत्रं प्रति आगच्छामः. प्रश्नः पृष्टः इति किञ्चित् अहं दर्शितवान्. अनिता भगिनी ततः पूर्वं कश्चन वदति हस्ताभ्यां चिनत्ति इति. इत्युक्ते सः परशोः प्रयोगं न कृतवान्, पुनः बाहुबलेन एव साधितवान्. अथवा परशुः हस्ते अस्ति चेदपि हस्तद्वयेन तस्य दृढं ग्रहणं कृत्वा एव तस्य प्रयोगः शक्यते. यदि कश्चन बालः तस्य भुजबलं नास्ति, सः परशुम् एव धर्तुं न शक्नोति, तर्हि कथम् इत्युक्ते हस्ताभ्यां चिनत्ति. गट्टियाಗಿ ಇಟ್ಕೋಬೇಕಪ್ಪ ಕೈಯಲ್ಲಿ, ಆವಾಗಲೇ ಆ ಕೆಲಸ ಆಗುತ್ತೆ. इदानीम् अनिता भगिनी पृष्टवती. अनिता भगिनी किं वदति, इदानीम् ಒಲಿಂಪಿಕ್ಸ್ ಕಾಂಪಿಟೇಷನ್ अस्ति, ಎಲ್ಲರ ಕೈಯಲ್ಲೂ ಒಂದೇ ಬಾಣ ಇದೆ, ಎಲ್ಲರಿಗೂ ಬಲ ಇದೆ, ಎಲ್ಲರಿಗೂ ಚಾತುರ್ಯ ಇದೆ, ಆದ್ರೂ ಒಬ್ಬನೇ ವಿನ್ನರು. ತತ್ರ ಕಿಂ ಕಾರಣಂ, ತತ್ರ ಕಹ ಕಿಂ ಸಾಧಕತಮಂ ಕಾರಣಂ ಅಂದ್ರೆ ಅಲ್ಲಿ ಎಲ್ಲರೂ ಒಂದೇ, ದೈವಾಧೀನಂ ಫಲಂ ಅಂತ ಹೇಳ್ಬೇಕು. ಆವಾಗ ವಾಕ್ಯ ಹಸ್ತಾಭ್ಯಾಂ ಬಲೇನ ಪರಶುನಾ ಚಿನತ್ತಿ ತ್ರಯಾಣಾಮಪಿ ಸಾಧಕತಮತ್ವಂ. ಇದ್ರಲ್ಲೂ ಏನು all the three will be in like Tritiya Vibhakti only. All three are important. For me, all three are important. It's Olympics competition. 4 ಜನ ಓಡ್ತಾ ಇದ್ದಾರೆ, ಎಲ್ಲರ ಹತ್ರನೂ ಸ್ಪೈಕ್ ಶೂಸ್ ಇದೆ, ಎಲ್ಲರ ಹತ್ರನೂ ಟ್ರೈನಿಂಗ್ ಆಗಿದೆ, ಎಲ್ಲರ ಹತ್ರನೂ ಸ್ಟಾಮಿನಾ ಇದೆ, ಎಲ್ಲರ ಹತ್ರನೂ ಫೋಕಸ್ ಇದೆ. ಎಲ್ಲ ಇದ್ರೇನೆ ಅಲ್ಲಿ ನಾವು ಫೈನಲ್ಸ್ ಹೋಗಕ್ಕಾಗೋದು. ಅಂತ ಟೈಮಲ್ಲಿ ಎಲ್ಲಾ ಪದಕ್ಕೂ ತೃತೀಯ ವಿಭಕ್ತಿ. ಕ್ಲಾಸ್ ಅಲ್ಲಿ ಕೇಳಿದ್ರಲ್ಲ, ಕ್ಲಾಸ್ ಅಲ್ಲಿ ಒಂದು ಎಕ್ಸಾಂಪಲ್ ಹೇಳಿದ್ರಿ ನೀವು ಕ್ಲಾಸ್ ಮಾಡ್ಬೇಕಾದ್ರೆ ಭಗಿನಿ, ನೀವೊಂದು ಎಕ್ಸಾಂಪಲ್ ಹೇಳಿದ್ರಿ ಹಸ್ತೇನ ಲೇಖನ್ಯ ಅಂತ. ತತ್ತು ಸಹಯುಕ್ತೆ ಅಪ್ರಧಾನೆ ವಿಷಯ. ಅದು ಇದು ಪಿತಾ ಪುತ್ರೇಣ ಸಹ ವಧೂ ದರ್ಶನಾರ್ಥಂ ಗಚ್ಚತಿ. ಅಲ್ಲ ಇನ್ನೊಂದು ಹೇಳಿದ್ರಿ ನೀವು, ಹಸ್ತೇನ ಲೇಖನ್ಯ ಲಿಖಾಮಿ ಅಂತ ಹೇಳಿದ್ರಿ ನೀವು ಒಂದ್ ಎಕ್ಸಾಂಪಲ್. ಅದಕ್ಕೆ ಭಗಿನಿ ಕೇಳಿದ್ರಿ ನೀವು. ಎರಡು ಇಂಪಾರ್ಟೆಂಟ್ ಅಲ್ವಾ, ಕೈ ಇಲ್ದೇನು ಬರೆಯಕ್ಕಾಗಲ್ಲ, ಲೇಖನಿ ಇಲ್ದೇನು ಬರೆಯಕ್ಕಾಗಲ್ಲ ಅಲ್ವಾ, ಎರಡು ಇಂಪಾರ್ಟೆಂಟ್. ಅದಕ್ಕೋಸ್ಕರ ಕೃತಿಯಲ್ಲಿದ್ಯಾ ಅಂತ ಹೇಳಿದ್ರಿ ನೀವು. ಅದಕ್ಕೆ ಭಗಿನಿ ಹೇಳಿದ್ರು ಕಾಲಲ್ಲಿ ಬೇಕಾದ್ರೂ ಬರಿಬಹುದು, ಆದ್ರೆ ಲೇಖನಿ ಇಂಪಾರ್ಟೆಂಟ್ ಅಂತ ಹೇಳಿದ್ರು ಭಗಿನಿ. ಅದೇ ಅದು ಸಂದರ್ಭ. ಇವಾಗ ಯೋಚನೆ ಮಾಡೋಣ, ಪ್ರಪಂಚದಲ್ಲಿ ಎಲ್ಲರೂ ಕಾಲಲ್ಲೇ ಬರೀತಾರೆ ಅಂತ ಯೋಚನೆ ಮಾಡೋಣ. We will think that is the normal, that in the world everybody does writing using their toes. anta sandarbhadalli ಏಷಃ ಮನೋಜಃ ಹಸ್ತೇನ ಲೇಖನ್ಯ ಲಿಖತಿ, तस्य वाक्यस्य बलम् अस्ति, प्रयोजनम् अस्ति. नो चेत् यदि सर्वे हस्तैः एव लेखनं कुर्वन्ति, तर्हि हस्तेन लेखन्या लिखति इत्यस्य वाक्यस्य प्रयोजनं नास्ति. ಏನ್ ಎಕ್ಸ್ಟ್ರಾ ಏನ್ ಹೇಳ್ತಾ ಇದೀನಿ ಅಲ್ಲಿ, ಏನು ಹೇಳ್ತಿಲ್ಲ. ಆ ಉದ್ದೇಶದಿಂದ ಭಗಿನಿ ಹೇಳಿದ್ರು, ಅತ್ರ ಲೇಖನಿ ಎಲ್ಲರೂ ಕೈಯಲ್ಲೇ ಬರೆಯೋದಪ್ಪ. ಯಾರಾದ್ರೂ ಕಾಲಲ್ಲಿ ಬರಿತಾ ಇದಾರೆ ಅಂದ್ರೆ ಆವಾಗ ನೀವ್ ಹೇಳ್ಬೋದು ಪಾದೇನ ಲೇಖನ್ಯ ಲಿಖತಿ ಏಷಾ ಇತಿ. ವಾಕ್ಯಂ should result in some bodha, it should result in some understanding. If suppose some guest comes to our house and ನನ್ನ ಮಗ ಕೈಯಲ್ಲಿ ಬರಿತಾ ಇದ್ದಾನೆಪ್ಪ ಅಂದ್ರೆ, ಯಾಕೆ ಇಲ್ಲಿವರೆಗೂ ಕೈಯಲ್ಲಿ ಬರಿತಾ ಇರ್ಲಿಲ್ವಾ ಅಂತ ಪ್ರಶ್ನೆ ಬರುತ್ತೆ. ಯಾಕೆ ಎಲ್ಲರೂ ಕೈಯಲ್ಲೇ ಬರೆಯೋದಲ್ವಾ, ಅದೇನು ಸ್ಪೆಷಲ್ ಆಗಿ ಹೇಳ್ತಾ ಇದೀಯಾ? ಇಲ್ಲ ನಾನು ತೃತೀಯ ವಿಭಕ್ತಿ ಅಭ್ಯಾಸ ಮಾಡ್ತಾ ಇದ್ದೀನಿ, ಅದಕ್ಕೋಸ್ಕರ ಹಸ್ತೇನ ಲೇಖನ್ಯ ಲಿಖತಿ ಇತಿ ವದಾಮಿ. ಓ ಆಯ್ತಪ್ಪ ಅಂತ ಹೇಳ್ತಾರೆ. ಏನೋ ಒಂದು ಪ್ರಯೋಜನ ಇರ್ಬೇಕು. ಅದ್ ನನ್ನ ಪ್ರಯೋಜನ ಏನು, ಅಸ್ತು ತೃತೀಯ ವಿಭಕ್ತೆ ಪ್ರಯೋಗ ಇತ್ಯೇವ ಮಮ ಪ್ರಯೋಜನ ತಸ್ಯ ಅಭ್ಯಾಸಃ. ಅತಃ ಸರ್ವತ್ರ ಅಹಂ ತೃತೀಯ ವಿಭಕ್ತಿಯ
तृतीया विभक्तिम् उपयुज्य एव वाक्यानि वदामि। हस्तेन लिखामि, पुस्तके हस्तेन, बलेन, आनन्देन लेखन्या लिखामि। तत्तु केवलम् अभ्यासार्थम् अस्ति। वाक्यं व्याकरणदृष्ट्या शुद्धम् अस्ति, किन्तु लोकव्यवहारे अस्य वाक्यस्य बलं नास्ति, प्रयोजनं नास्ति, प्रयोजनम् अल्पम् अस्ति। ಓಕೆನಾ? ಸೊ ಇದು ಸಾಧಕತಮಂ ಯಾವುದು ಅಂತ ಗೊತ್ತಾಯ್ತು. ಅತ್ರ ಕರ್ತೃಕರಣಯೋಃ ತೃತೀಯ ಇತಿ ಅನೇನ ಸೂತ್ರೇಣ ತೃತೀಯ ವಿಭಕ್ತಿ. ಇನ್ನೊಂದು 2 ಸೂತ್ರ ಬರಿಬೇಕಾಗಿತ್ತು, ಟೈಮ್ ಸಿಗ್ಲಿಲ್ಲ. ಇದು ಸೆಲ್ಫ್ ಸ್ಟಡಿ ಅಂತ ಇಟ್ಕೊಂಡ್ಬಿಡೋಣ, ಯಾಕೆಂದ್ರೆ ಸಿಂಪಲ್. ದಾನ ವಿಷಯ ಕರ್ಮಣ ಎಂ ಅಭಿಪ್ರೈತಿ ಸಹ ಸಂಪ್ರದಾನಂ. ಇಲ್ಲಾಂದ್ರೆ ನಾನು ಬರಿಬೇಕಾದ್ರೆ ನೋಟ್ಸ್ ಮುಗಿಸ್ಬಿಟ್ಟು ಕಳಿಸ್ತೀನಿ. ಏನಾದ್ರು ಡೌಟ್ ಇದ್ರೆ ನಾವು ಗ್ರೂಪ್ ಅಲ್ಲಿ ಚರ್ಚೆ ಮಾಡ್ಕೋಬಹುದು. ಲಾಸ್ಟ್ 2 ಸೂತ್ರ. ಸಂಪ್ರದಾನ ಇಲ್ಲ ಮಹೋದಯ ಪರೀಕ್ಷೆಗೆ. ಚತುರ್ಥಿ ಇದೆ ಅಲ್ವಾ? ಇಲ್ಲ ಚತುರ್ಥಿ ಫಸ್ಟ್ ಸೂತ್ರ ಇದೆ, ಒಂದು ಮಾತ್ರನೇ ಇರೋದು. ಕರ್ಮಣ ಸಂಪ್ರದಾನ ಅದು ಒಂದೇ ಇರೋದು. तर्हि वदिष्यामि, ग्रन्थं पश्यन्तु। कर्मण इत्युक्ते कर्मपदेन यम् अभिप्रैति, यम् अत्र अभिप्रैति नाम ನಾವು ಕನ್ನಡದಲ್ಲಿ ಅಭಿಪ್ರಾಯ ಅಂತ ಅರ್ಥ ತಗೋಬಾರ್ದು. ಅದು ಮುಖ್ಯ ಇಲ್ಲಿ ಹೇಳ್ಬೇಕಾಗಿರೋ ವಿಷಯ. ಅಭಿಪ್ರೈತಿ ಅನ್ನೋದು ಅದಕ್ಕೆ ಒಂದು ವಿಶೇಷ ಅರ್ಥ ಇದೆ. ಅದೇ ಅರ್ಥ ವೃತ್ತಿ ವಾಕ್ಯದಲ್ಲಿ ಬರ್ದಿದ್ದಾರೆ. ಅಭಿಪ್ರೈತಿ ನಾಮ ಅಭಿಸಂಬದ್ಧುಂ ಇಚ್ಛತಿ. ಮಮ ಕರ್ಮ ಸಂಜ್ಞಕೆ ಕರ್ಮ ಸಂಜ್ಞಕೇನ ದ್ರವ್ಯೇಣ ಯಂ ಅಭಿಸಂಬದ್ಧುಂ ಇಚ್ಛತಿ ಸಹ ಸಂಪ್ರದಾನ ಸಂಜ್ಞಃ ಸ್ಯಾತ್. इत्युक्ते मम हस्ते कूपी अस्ति, एतत् द्रव्यं नाम पदार्थः। मम हस्ते कूपी अस्ति, एतं पदार्थं, एतां कूपीम् अहम्, अत्र मम मित्रम् अस्ति, तस्य नाम सुरेशः। अहम् एतां कूपीं सुरेशेण सह अभिसंबद्धुं कर्तुम् इच्छामि, अभिसंबद्धुम् इच्छामि. That means there is a transfer of this padartha from me to the other person. Abhisambadhum nama to get related to. Which transfer of what? There has to be a transfer of some dravya. Dravya means some padartha to another person. To whom it is getting transferred, that person will get sampradana sanya. And that sampradana sanya will always be denoted by chaturthi vibhakti. Vipraya gam dadati. Atra dana karta gorupa karmana dana karta eha danam karoti. Data saha kasya danam karoti? Go padarthasya. Tatra karma padam gohu. अतः द्वितीया विभक्तिः गाम. गोरूप कर्मणा द्रव्येण विप्रम् अभिसंबद्धुम् इच्छति. इत्युक्ते सः गोपदार्थः विप्रेण संबद्धः भवतु, विप्रेण संबद्धः भवतु इति एषः दानकर्ता दाता इच्छति. अतः विप्रः संप्रदानसंज्ञकः भवति इत्येव अत्र अर्थः. ಅವಗತಂ ವಾ? ಯಾರು ರಿಸೀವ್ ಮಾಡ್ಕೊಳ್ತಿದ್ದಾನೋ ಅವನು ಚತುರ್ಥಿ ವಿಭಕ್ತಿಯಲ್ಲಿ ಇರ್ತಾನೆ. ಅವ್ರು ಚತುರ್ಥಿ ವಿಭಕ್ತಿಯಲ್ಲಿ ಇರಲ್ಲ. ಯಾರು ರಿಸೀವ್ ಮಾಡ್ತಾರೆ, ಯುವರ್ ಆನ್ಸರ್ ಇಸ್ ಕರೆಕ್ಟ್, ಬಟ್ ಯು ಕ್ಯಾನ್ ನಾಟ್ ಮಿಸ್ ದ ಸ್ಟೆಪ್ಸ್ ಇನ್ ವ್ಯಾಕರಣಂ. ಯಾರು ರಿಸೀವ್ ಮಾಡ್ತಾರೋ ಅವರು ಸಂಪ್ರದಾನ ಸಂಜ್ಞಾ. ಸಂಪ್ರದಾನ ಸಂಜ್ಞಾ ಆಗಿದ್ದಕ್ಕೆ ಚತುರ್ಥಿ. ಕರೆಕ್ಟ್. ಎ ಇಸ್ ಈಕ್ವಲ್ ಟು ಬಿ, ಬಿ ಇಸ್ ಈಕ್ವಲ್ ಟು ಸಿ, ದೇರ್ಫೋರ್ ಎ ಇಸ್ ಈಕ್ವಲ್ ಟು ಸಿ. ಕರೆಕ್ಟ್. ಬಟ್ ಈ ವ್ಯಾಕರಣದಲ್ಲಿ ಎ ಇಸ್ ಈಕ್ವಲ್ ಟು ಸಿ ಅಂತ ಹೇಳಂಗಿಲ್ಲ. ಎ ಇಸ್ ಈಕ್ವಲ್ ಟು ಬಿ, ಬಿ ಇಸ್ ಈಕ್ವಲ್ ಟು ಸಿ. ನಾವು ಯಾರಿಗೆ ಕೊಡ್ತಾ ಇದೀವೋ ಅವನು. ಯಾರು ಕೊಡ್ತಾ ಇದೀವೋ. ಇದಾನಿ ಮಾತ್ರ ದ್ರವ್ಯಂ ಇತಿ ಉಕ್ತಂ. ಅಹಂ ಶಿಷ್ಯಾಯ ಜ್ಞಾನಂ ದದಾಮಿ. ಶಿಷ್ಯ ಚತುರ್ಥಿ. किन्तु किं ज्ञानं द्रव्यं वा? अनेक रूपं भवति ज्ञानं. तदेव ज्ञानं नाम अहं ग्रन्थं ददामि चेदपि ज्ञानं ददामि, अहं बोधनं प्रवचनं ददामि चेदपि ज्ञानं ददामि, अहम् आशीर्वादं करोमि चेदपि ज्ञानोदयः भवति,
Dravyam nama, we should not take it technically as only physical, tangible as idu. Idu. Aham shishyaya protsaham dadami. Encouragement इति. अस्तु तर्हि अत्र कर्मण तर्हि मिक्किरदेनु ಅಂದ್ರೆ ಸಹಯುಕ್ತೆ ಅಪ್ರಧಾನೆ ಅದೊಂದೇ ಸೂತ್ರ, ಅದು ಬಹುಶಃ ಸಿಂಪಲ್ ಇದೆ. ಮತ್ತೆ ಇನ್ನೊಂದು ವಿಸ್ತರವಾಗಿ ಯಾವ್ದು ಚರ್ಚೆ ಮಾಡಿಲ್ಲ ಅಂದ್ರೆ ಅಕಥಿತಂ ಚ ಅನ್ನೋದು. ಅದು ಅನಿತಾ ಭಗಿನಿ ಕೇಳಿದ್ರು, ನಾನು ಅದಕ್ಕೆ ನೋಟ್ಸ್ ಬರ್ಲಿಕ್ಕೆ ನನ್ ಟೈಮ್ ಸಿಗ್ಲಿಲ್ಲ. ಆದ್ರೆ ಇದೆರಡು ನೋಟ್ಸ್ ಬರ್ದ್ಬಿಟ್ಟು ಅವಾಗ ಈ ಪರೀಕ್ಷೆಗಾಗಿ ವಿಭಕ್ತ್ಯರ್ಥ ಪ್ರಕರಣ ಸಂಪೂರ್ಣವಾಗುತ್ತೆ. ನಾನು ಇಲ್ಲಿಗೆ ಸ್ಟಾಪ್ ದ ಸ್ಕ್ರೀನ್ ಶೇರಿಂಗ್. ಮಹೋದಯ, ಸಂಪ್ರದಾನ ಅಂದ್ರೆ ಏನು? उत्तमः प्रश्नः. सम्प्रदानम् इत्यस्य कः अर्थः?